अथो श्रीमद्भागवत महापुराण परमहंस संहितायां वैयासिक्यां षष्ठ स्कंधे प्रथमोध्याय प्रारंभ। श्री परीक्षित वाच निवृत्त मार्ग कथित आदो भगवता यथा क्रमो योगोपलब्धेन ब्रह्मणा यत् संस्कृति। श्री परीक्षित वाच निवृत्ति मार्ग कथित आदो भगवता यथा क्रमो योगोपलब्धेन ब्रह्मणा यत् संस्कृति। प्रवृत्तिलक्षणश्चैव त्रैगुण्यो विषयो मुने जोऽसौ अलीन प्रकृतिर्गुणसर्गो पुनः पुनः। श्री परीक्षित वाच निवृत्ति मार्ग कथित आदो भगवता यथा क्रमो योगोपलब्धेन ब्रह्मणा यत् संस्कृति। प्रवृत्तिलक्षणश्चैव त्रैगुण्यो विषयो मुने जो असौ अलीनो प्रकृतिर्गुणसर्गः पुनः पुनः। अधर्मलक्षणा नाना नरकाश्चानुवर्णितः मन्नन्तरश्च व्याख्यातु आद्यो स्वयंभुवो यत् प्रियव्रतोत्तानपादुर्भंसहस्तच्चरितानि च दीपो वर्षो समुद्राद्री नदुद्दानवनोऽस्पतीन धरामण्डलसंस्थानं भागोलक्षणं मानतः योतिषां विरोराञ्च यथेदम् अश्रीयद्विभुः अधुनेहो महाभागो यथैव नरकात् नरः अधुनेवो महाभागो यथैव नरकात् नरः। नानोग्रो जातो नानो नेयात् तन्मे व्याख्यातमर्हसि। श्रीसुकुवाचो नो चेत् इहोवापोचितिं यथा अंहसा कृतस्य कुर्यात्मन उक्तिपानिभि। श्रीसुकुवाच नो चेत् इहोवापोचितिं यथा अंहसा कृतस्य कुर्यात्मन उक्तिपानिभिः। ध्रुवं स वै प्रेतो नरकानुपैति जे कीर्तिता मे भवतः स्तिग्मो जातो नः। तस्मात्पुरैवाशीह पापो निष्कृतौ जतेतो मृत्युरभिपद्यतात्मना। तस्मात्पुरैवाशु इहो पापो निष्कृतौ जतेतो मृत्युरभिपद्यतात्मना। दोषस्य दृष्ट्वा गुरुलाघवं यथाभिषक चिकित्सेत रुजां निदानवित्। श्रीरजुवाच दृष्टश्रुताभ्यां यत् पापं जनन् ओपि आत्मनो अहितं करोति भूयो विवशः प्रायश्चित्यं मथो कथं। श्रीराजुवाच दृष्टश्रुताभ्यां यत् पापं जानन् ओपि आत्मनो अहितं करोति भूयो विवशः प्रायश्चित्यं मथो कथं। कचिद् निवर्तते अभद्रात् क्वचित् चरति तत्पुनः प्रायश्चित्तम् अथो अपार्थं मन्ये कुञ्जरशौचवत्। श्री भद्रायणी उवाचो कर्मणा कर्मो निर्हारो न हि अत्यन्तिक ईषते अविद्वद् अधिकारित्वात् प्रायश्चित्तं विमर्शनं नास्नातुः पथ्यमेवान्यं बाधयोः अभिभवन्ति एवं नियमकृत् राजन् सनैक्षेमाय कल्पते। तपसा ब्रह्मचर्येण समेन दमेन च त्याग
स्त्यागेनो सत्तो सौचाभ्याम जमेनो नियमेनो वा देहो बागो बुद्धिजम धीरा धर्मज्ञः श्रद्धया नितः क्षिपन्ति अघम महदोपि वेणु गुल्मो मिबानलः केचिद् केवलया भक्त्या वासुदेव परायणः अघम धुन्वन्ति कात्स्नेन निहारमिव भास्करः न तथा हि अगवान् राजन् पुयेतो तप आदिभिः यथा कृष्णार्पितो प्राणः तत्पुरुष निषेवया सद्रीचीनो हि अयम लोके पन्तः क्षेमो अगतो वयः सुशीलः साधवो यत्रो नारायणो परायणः प्रायश्चित्तानि चिरनानि नारायणो परान्मुखं न निष्पनन्ति राजेन्द्रो सुराकम्बो मिवापगः स्रकीद मनः कृष्ण पदारविन्दयोर् निवेशितं तद्गुणो रागै यदि जैरिहो नाते यमं पाशो भृतश्च तद्भटानो स्वप्नयोऽपि पश्यन्ति चिरन निष्कृताः सकीत सकीत मनः कृष्ण पदारविन्दयोर् निवेशितं तद्गुण रागी जैरिहो सकृत मनः कृष्ण पदारविन्दयोर् निवेशितं तद्गुणरागी जैरिहो नाते हि जमं पाशो भृतश्च तद्भटानो स्वप्नेऽपि पश्यन्ति चिरनो निष्कृतः तत्रोचो उदाहरन्तीमितिहासं पुरातनं दूतानां विष्णो यमयोः संवादस्त्वं निबोध मे अत्रोच उदाहरन्तीमितिहासं पुरातनं दूतानां विष्णुयमयोः संवादस्त्वं निबोध मे कन्नकुब्जे द्विजः कश्चिद्दासीपोतिरजामिलः नाम्ना नष्टो सदाचारो दास्या संसर्गो दूषितः बन्धक्षयी कैतवैश्चौर्यैर्गर्हितां वृत्तिमा स्थितः बिभ्राद कुटुम्बो मसुचिर जातो नायामासो देहिनः एवं निवोसतहस्तस्यो लालो यानसो तत्सुतानो कालो अत्तगाद महानो राजन् अष्टाशीति आयुः समः एवं निवोसतहस्तस्यो लालो यानसो तत्सुतानो कालो अत्तगाद महानो राजन् अष्टाशीति आयुः समः तस्सो प्रवयसो पुत्रादशो तेषां तु यो अवमः बालो नारायणो नाम्ना पित्रोश्च दयितो भृशं सबद्धहृदयः तस्मिन् अर्वके कलभाषिणि निरीक्षमाणस्तत्लीलां मुमुदे जठरो भृशम् भुञ्जानो प्रपिबनो खादन् बालकं स्नेहोजन्त्रितः भोजयन् पायनन् मूढो नो वेदो आगतमन्तकं स एवं वर्तमानो अज्ञो मृत्युकालो उपस्थिते मतिञ्चकारो तनये बाले नारायण आवये स एवं वर्तमानो अज्ञो मृत्युकालो उपस्थिते मतिञ्चकारो तनये बाले नारायण आहवये स्वपाशपाशो हस्तां स्त्रीणो दृष्ट्वा पुरुषानो अतिदारुणानो वक्रोत्तुण्डान् ऊर्ध्वरोमणो आत्मनं नेतुमागतानो दूरे किरणकासक्तं पुत्रं नारायणाहवयं प्लावितेन सरेण उच्चैराजुहावकुलेन अकुलेन्द्रियः दूरे किरणकासक्तो
दूरे किरो न का सक्तम पुत्रम नारायणाय हवयम प्लावितेन सरेन उच्चैराजु हावा कुलेन्द्रियः निशम्मो म्रियमानसो मुकुतो हरिकीर्तनम भर्तुर्नामो महाराज पार्षदः सहसा पातन विकर्षतो अन्तर्हृदयाद् दासीपोति रजामिलम् जमो प्रेष्यानो विष्णुदूता वरयामासु रोजसा उचूर्निषेधितास्तांस्ते वैवस्वतो वैवस्वतो पुरोसरा केजुयं प्रतिषेध्यारो धर्मराजस्व शासनम् कशो वकूत आयतः कस्मादस्यो निषेधत किं देवा उपोदेवा वा जूयं किं सिद्धसत्तमः सर्वे पद्मोपलाशाक्षः पीतो कौसेयवाससः किरीटिनः कुण्डलिनः लसत्पुष्करमालिनः सर्वे च नूतनो वयसः सर्वे चारु चतुर्भुजः सर्वे च नूतनो वयसः सर्वे चारुश्चतुर्भुजः धनुर्निषंयासी गदा सङ्कोचक्रायुधश्रियः सर्वे च नूतनो वयसः सर्वे चारुश्चतुर्भुजः धनुर्निषंयासी गदा सङ्कोचक्रा चक्राम्बुजश्रियः दिशो वीतिमीरालोकः दिशि वीतिमीरालोकः कुर्वन्तः सेन तेजसा किमर्थं धर्मपालस्य किङ्करानो न निषेधत श्रीसुकुवाच इत्युक्ते यमो दूतैस्ते वासुदेवोक्तोकारिणः तानो प्रत्युचुः प्रहस्येदं मेघगम्भीरया गिरा श्रीविष्णुदूताचु श्रीविष्णुदूताचु जुयम्बै धर्मराजस्य हि निर्देशकारिणः ब्रूतो धर्मस्य नः सत्यं जच्चु धर्मस्य लक्षणं कथं सिद्ध्रियते दण्डः किं वा स्वस्थानमीप्सितम् दण्ड्यः किङ्कारिणः सर्वे अहोषित् कतिचित् नृणां सी जमदूताचुः वेदो प्रणिहितो धर्म हि अधर्मस्तद्विपर्ययो वेदो नारायणः साक्षात् स्वयंभूरीति सुश्रम जेनो स्वधाम्न्योमि जेनो स्वधाम्नि ओमि भावा रजो हो सत्तो तमो मया गुणो नाम क्रियारूपैर्विभावन्ते यथा तथम् सूर्योऽग्निः खं मरुद्देवः सोमः सन्ध्याहनी दिशः सूर्योऽग्निः खं मरुद्देवः सोमः सन्ध्याहनि दिशः कङ्कुः स्वयं धर्म इति हि एते दैहस्य साक्षिणः जमदूता उचुः वेदो प्रणिहित धर्म हि अधर्महस्तद्विपर्ययो वेदो नारायणः साक्षात् स्वयंभूरीति सुश्रुम जेनो स्वधाम्नि ओमि भावा रजः सत्तो तमोमयः गुणो नाम क्रियारूपैर्विभावन्ते यथा तथम् सूर्योऽग्निः खं मरुद्देवः सोमो सन्ध्याहनि दिशः कङ्कुः स्वयं धर्म इति हि एते दह्यसो साक्षिणः एतैरधर्मो विज्ञातः स्थानं दन्दस्य युज्यते सर्वे कर्मानुरोधेन दन्दम् अर्हन्ति कारिणः सम्भवन्ति हि भद्राणि विपरीतानि चानोघा कारिणं गुणोऽसङ्गोऽस्ति देहो वानो न हि अकर्मकृत्
संभवन्ति हि भद्राणि विपरीतानि चानोघा कारिणं गुणसर्ग अस्ति देहोवानो नहि अकर्मकृत जेनो जावानो यथा अधर्मो धर्मो वेहो समीहिता स एवो तत्फलं भुङ्क्ते यथा तावत् अमुत्र वै जेनो जवानो यथा धर्मो धर्मो वेहो समीहितः स एवो तत्फलं भुङ्क्ते यथा तावदमुत्र वै यथेहो देवपवराश्रयैर्विद्वमुपलभते भूतेषु गुणवैचित्रात् तथान्नत्रानुमीयते वर्तमानो अन्नयोः कालो गुणाभिज्ञापको यथा एवं जन्मानि अयोरेतद्धर्माधर्मो निदर्शनं वर्तमानो अन्नयोः कालो गुणोभिज्ञापको यथा एवं जन्मान्नयोरेतद् धर्माद् अधर्मो निदर्शनं मनसैव पुरे देवः पूर्वो रूपं विपश्यति ननु मीमांसति अपूर्वं मनसा भगवानज यथाज्ञोस्तमसा युक्तो उपास्ते व्यक्तमेव हि न वेदो पूर्वं अपरं नष्टो जन्म श्रुतिस्तथा पंचभिः कुरुते स्वार्थानो पंचो वेदाथो पंचभिः एकस्तु षोडशेन त्रिण स्वयं सप्तोदशोमश्नुते तदेतत् षोडशकलं लिंगं शक्तित्रयं महत् धत्ते अनुसंसृतिं पुंसि हर्षो शोको भयार्तिदं देहि आज्ञो अजितो षड्वर्गो नेच्छनो कर्माणि कार्यते कोशकारो इवात्मानं कर्मणाच्छाद्यो मुह्यति नहि कश्चित् क्षणमपि यातु तिष्ठति अकर्मकित् कार्यते हि कार्यते ही अवसह कर्म गुणैः स्वाभाविकैर्बलात् लब्धानिमित्तम् अव्यक्तम् व्यक्त्याव्यक्तं भवति उतो यथा योनि यथा बीयं स्वभावेन बलीयसा एषो प्रकृतिसङ्गेन पुरुषस्य विपर्ययो आसीद् स एव न चिराद ईशो संज्ञाद विलीयते अयम हि श्रुतो संपन्नः शीलो वृत्तो गुणालयो धृतो ब्रतो मृदुर्दन्तो सत्यवाङ् मन्त्रो विसूचिः गुरुवग्नि अतिथि वृद्धानां शुश्रूषुरणहंकृतः सर्वभूतो सृहित् साधुर्मृतभागो अनुसूयकः एकदा असौ वनं यातो वृत्तिसन्देशकृत् द्विजः आदायो ततो आवृतः फलपुष्पो समित्कुशान् ददर्शो कामिनम् कंचित क्षुद्रम सहो भूयिश्रया पीत्वा च मधुमैरेयं मदाद् घूर्णित नेत्रया ददर्शो कामिनं कंचित क्षुद्रम सहो भूयिश्रया पीत्वा च मधुमैरेयं मदाद् घूर्णित नेत्रया मत्तया विस्लत् निव्या व्यपेतं निरपत्रपम्
मत्तया विश्लाथं निव्या व्यापीतं निरपत्रपं क्रीडन्तं अनुगायन्तं हसन्तं अनयान्तिकी मत्तया विश्लाथं मत्तया विश्लाथं निव्या व्यापीतं निरपत्रपं क्रीडन्तं अनुगायन्तं हसन्तं अनयान्तिकी दृष्ट्वा त्वं कामो लिप्तेन बहुना परिरम्भितां जगामो हित क्षयवशं सहसैव विमोहिता स्तंभयन्न आत्मना आत्मनम् जावत् सत्यं यथासुतम् न ससाको समाधातुं मनो मदनुवेपितं तस्मिन् निमित्तो स्मरोव्याजो गृहग्रस्थो विचेतनः तमेव मनसा धायन् स्वधर्माद् विरोरामः तमेव तस्यामासो पितृर्नार्थेन यावता ग्राम्यैर्मनोरथैकामहि प्रसीदेतु यथा तथा विप्रां सभार्यम् अप्रौढं कुले महति लम्बितां विससर्या चिरात् पापः सैरण्यापाङ्गो विदधि यतः स्ततश्चोपनिन्य नायतो अन्नायतो धनं बभारस्यः कुटुम्बिन्यः कुटुम्बं मन्दधीरयम् यद् असौ शास्त्रम् उल्लङ्घो स्वैराचार्योऽतीपि विगर्हितो अवर्ततो चिरं कालो मघायुरसचिर्बम्मलात् ततो एनं दण्डपाने सकाशं कृतकिल्बिषं निश्यामो अकृतो निर्वेशम् यत्रो दण्डेन शुद्धति इति श्रीमद्भागवते महापुराणे भवंससंहितायां वैयासिक्यां षष्ठस्कन्धे अजामिलोपाख्याने श्रीविष्णुजमपुरुषसंवादे प्रथमोऽध्यायः समाप्तः इति श्रीमद्भागवते महापुराणे भवंससंहितायां वैयासिक्यां षष्ठस्कन्धे अजामिलोपाख्याने विष्णुयमपुरुषसंवादे प्रथमोऽध्यायः अथो श्रीमद्भागवते महापुराणे भवंससंहितायां वैयासिक्यां षष्ठस्कन्धे द्वितीयोऽध्यायः प्रारम्भः सी बद्रायन उवाच एवं ते भगवद्दूता यमदूताभिभाषितम् उपोधार्याथो तानो राजन् प्रत्याहुर्नयको विदहासि विश्वदूता उचु अहो कष्टं धर्म दृशाम् अधर्मः स्पृशति सभं यत्रा दण्डेषु अपापेषु दण्डो जैर्धीयते विथा प्रजानं पितरो ये च शास्तारोः साधवो समः यदि सत्येषु वैषम्यं क यान्ति शरणं प्रजा यद्यद् आचरति श्रेया नितरस्तत्तदीहते स यत्प्रमाणं कुरुते लोकोस्तदनुवर्तते यस्याङ्के शिर आधायो लोकोः सपिति निवृतः स्वयं धर्मम् अधर्मम् वा न हि वेदो यथा पशुः यस्याङ्के शिर आधायो लोकः स्वपिति निवृतः
स्वयं धर्म अधर्मम धर्मम अधर्मम वा नहि वेदो यथा पशु स कथम न्यार्पितात्मनम स कथम न्यार्पितात्मनम कृतम मैत्रो मैत्रम अचेतसम स कथम न्यार्पितात्मनम कृतो मैत्रम अचेतनम विश्रम्भनीयो भूतानां सघ्रीणो दग्धुम अर्हति अयम हि कृतो निर्वेशो जन्म कच्च हंसामपि यद्व्याजहारो विवसो नामो सस्तयनम हरे अयम हि कृतो निर्वेशो जन्म कच्च हंसामपि यद्व्याजहारो विवसो नामो सस्तयनम हरे एतेनैव हि अगोनो अस्योकृतं स्वाद अगनिष्कृतं जदा नारायणायेति जगादो चतुरक्षरं स्तेनः सुरापो मित्रद्रुग ब्रह्मा गुरुतल्पगः स्त्रीराजो पितृ गोहन्त्या जे च पातकीन अपरे सर्वेषाम् ओपि अगोवताम् इदमेव सुनिष्कृतं नामो व्याहरणं विष्णोर्यतस्तद्विषयामतिः न निष्कृतैरुदितैर्ब्रह्मोपाधिभिस्तथा विशुद्धति अगवानो भृतादिभिः न निष्कृतैरुदितैर्ब्रह्मवादिभिस्तथा विशुद्धति अगवानो भृतादिभिः यथा हरिर्नामो पदैरुदाहृतैस्तदुत्तमश्लोको गुणोपोलम्बकं नैकान्तिकं तद्हि कृतेयोऽपि निष्कृते मनः पुनर्धावति चेद् असत्पते तत्कर्म निरहारम् अभीप्सतां हरेर्गुणानुवादः खलु सत्त्वभावनः नैकान्तिकं तद्हि कृतेऽपि निष्कृते मनः पुनर्धावति चेद् असत्पते तत्कर्म निरहारम् अभीप्सतां हरेर्गुणानुवादः खलु सत्त्वभावनः अथैनम् आपोनयतो कृताशेषाघो निष्कृतं जदसो भगवन्नामो म्रियमानः सम अग्रहित अथैनम् आपोनयतो कृताशेषाघो निष्कृतं जदसो भगवन्नामो म्रियमानः समग्रहित साङ्ख्यत्वं परिहास्यं वास्तवं हेलनमेव वा वैकुण्ठनाम गहनम् अशेषागहरं विदुः पतितः स्खलितो भग्नो सन्द्रष्टस्तप्तो आहतः हरिरिति अवसे नेहाहो पुमानो नार्हति यातनः गुरूणां च लघूनां च प्रायश्चित्तानि पापानां ज्ञातोक्तानि महर्षिभिः त्वयिस्तानि अघानि पूयन्ते तपोदानो भ्रतादिभिः नाधर्मजं तद्हृदयं यद् अपीशाङ्घ्रि सेवया अज्ञानाद् अथोवा ज्ञानात् उत्तमश्लोको नाम यत् संकीर्तितमघं पुंसो दहेदेधो यथा नलः अज्ञानात् अथवा ज्ञानात् उत्तमश्लोको नाम यत् संकीर्तितमघं पुंसो दहेदेधो यथा नलः यथा अगदं बीर्जतमम् उपयुक्तं यदृच्छया
अज्ञानो तो ओपी आत्मगुणम कुर्यात् मंत्रो ओपी उदाहृतः शिशुवाच त एवं सु विनिर्णय धर्मं भागवतं निपु तम जाम्य अप तम जाम्यपासात् निर्मुच्यो विप्रम मृत्योरमुमोचन इति प्रत्युद्धीता याम्या दूता जात्वा जमांतिकं जम्राज्ञीत यथा सर्वं आचक्षु अरिंदम दीयः पाशात् विनिर्मुक्तो गतो भि प्रकृतिं गतः भवन्ति शिरसा विष्णुः किंकरानो दर्शनोत्सवः त्वं विभिक्षुम अभिप्रेतो महापुरुषो किंकरः सहसा पश्यतोस्तस्यो तत्रांतर धीरे अनग त्वं विवक्षुम अभिप्रेतो त्वं विवक्षुम अभिप्रेतो महापुरुषो किंकरः सहसा पश्यतोस्तस्यो तत्रांतर धीरे अनग अजामिल ओपी अथाकर्णो दूतानं जमकृष्णयोः अथाकर्णो दूतानं जमकृष्णयोः धर्मं भागवतं सूद्यं त्रैवेद्यं च गुणाश्रयं भक्तिमानो भगवति आसु महात्मो श्रवणाधरे भक्तिमानो भगवति आसु महात्मो श्रवणाधरे अनुतापो महानासित स्मरतु अशुभो मात्मनः अहो मे परमं कष्टम अभूत् अभिजितात्मनः जेनो प्लावितं ब्रह्मो वृषोल्यां जयतात्मना धिङ्मां विगर्हितं सद्भिर् दुष्कृतं कुलकज्जलं हित्वा बालं सतीं जो अहं सुरापीतं असतीं मगाम वृद्धौ अनाथौ पितरौ न्यान्यो बंधु तपस्विनौ अहो मया अधुना त्यक्तो अकृतज्ञेन नीचवत् सो अहम् व्यक्तं पतिष्यामि नरके भ्रीषोदारुणे धर्मघ्ना कामिनो यत्रो विन्दन्ति यमयातनः किमिदं स्वप्नो अहोषित् साक्षात् दृष्टो मिहाद्भुतं क याता अद्य तेजे मां व्याकर्षन् पाशोपानयोः अथोते क्व गतः सिद्धाश्चारुदर्शनः व्यमोचयन् नियमानानं बध्यापाशोरधो बध्यापाशोरधो भुवः अथापि मे दुर्भगस्य विभूदोत्तमदर्शनि भवितव्यं मङ्गलेन दीनात्मा मे प्रसीदति अन्यथा म्रियमानस्य ना असूचेर्वृषलीपतिः वैकुंठनाम गहनम जिह्वा वक्तुम इहार्हति क चाहम कीतवः पापो ब्रह्मग्नो निरपत्रपः क च नारायणेति एतद् भगवद्नाम मंगलम क च अहम कीतवः पापो ब्रह्मग्नो निरपत्रपः क्वच नारायणेति एतद् भगवन्नाम मंगलम् सो अहम् तथा
यति स्वामी यतश्चित्तेन्द्रियानि लह यथा न भूयो आत्मानम् अंधे तमसि मज्जये विमुच्योतम इमं बंध्यम अविद्या काम कर्मजम सर्वभूतो सृहिच्छान्त्रो मैत्रियो करुणो आत्मवान मोचये ग्रस्तो मात्मानम यशित मय्यात्ममायया मोचये ग्रस्तमात्मनम योषित मर्यामात्ममायया विक्रीडितो जैवा अहम कीडामि गो इवाधमः ममाहमिति देहादु हित्याम मिथ्वार्थो धीर्मतिम ममाहमिति देहादौ हित्वा मिथ्वार्थो धीर्मतिम धास्ये मनो भगवती शुद्ध्यम तत्कीर्तनादिभिः इति यातोसु निर्वेदः क्षणो संगेन साधुसु गंग्याद्यारम उपेयायो मुक्तो सर्वानुबंधनः स एतस्मिन् देवो सदनो आसीनो योगमस्थितः प्रत्ताहितेन्द्रियो ग्रामो जुजोजो मनोआत्मनि ततो गुणेभ्यो आत्मनम विजुज्यात्मो समाधिना जुजुजे भगवद्धाम्नि ब्रह्मण्य अनुभवात्मनि जर्हि उपारतो धीस्तस्मिन् नद्राक्षित पुरुषानपुरः उपोलभ्योपोलवधानो प्राग्भवन्ति शिरसादियः जर्हि उपारतो धीः स्तस्मिन् नद्राक्षित पुरुषानपुरः उपोलभ्योपोलवधानो प्राग्भवन्ति शिरसादियः हित्वा कलेवरं तीर्थे गंगायं दर्शनात् अनु सद्यो स्वरूपं जगृहे भगवत्पार्श्ववर्तिनां स्वाकं विहाय सा विप्रो महापुरुषो किंकरे हैमं विमानं मारुह्यो जयो यत्रो श्रियः पतिः एवं स विप्लावितो सर्वो धर्मा दाश्यः पतितो गर्हो कर्मणा एवं स विप्लावितो सर्वो धर्मा दाश्यः पोतिः पतितो गर्हो कर्मणा निपत्तमानो निरये हतो व्रतः सद्यो विमुक्तो भगवन् नाम गृह्णन् नातो परम कर्मो निबंध्य कृतंत्यम मुमुक्षतां तीर्थपदानु कीर्तनात् नातो परम कर्मो निबंध्य कृतंतनम मुमुक्षतां तीर्थोपादानु कीर्तनात् न यत् पुनः कर्मसु सज्जते मनो रजस्तमभ्यां कलीलं ततो अन्यथा जा एतं परमं गुह्यम् इतिहासम् अघापहं श्रृण्वात् श्रद्धया युक्तो यस्यो भक्त्यानुकीर्तयेत् न वैष नरकं याति नेक्षितो यमो किंकरोऽयि यद्यपि अमंगलो मर्तो यद्यपि अमंगलो मर्तो विष्णुलोके महीयते म्रियो मानो हरेर्नाम गृह्णन् पुत्रोपचारितं म्रियमानो हरेर्नाम गृह्णन् पुत्रोपचारितं अजामिलोऽपि अगाध्याम किमुतो श्रद्धया गृह्णन् इति श्रीमद्भागवत महापुराण परमहंस संहितायां वैयासिकां षष्ठ स्कंधे अजामिलोपाख्याने द्वितीय अध्याय समाप्तः। इति श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिकां षष्ठ स्कंधे अजामिलोपाख्याने द्वितीय अध्याय समाप्तः। अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिकां षष्ठ स्कंधे तृतीयोध्याय प्रारंभः श्रीराजुवाच निशम्मदेवः स भटोपवर्णितं
श्री राजोवाच निशम्म देवः स भटोपवर्णितं प्रत्याहो किं तानोऽपि धर्मराजा एवं हताज्ञो विहतानो मुरारेर नैर्देशी कैर्जस्सो वसे जनो अयम् सिरजुवाचो निशम्म देवः स भटोपवर्णितं प्रत्याहो किं तानोऽपि धर्मराजा एवं हताज्ञो विहतानो मुरारेर नैर्देशी कैर्जस्सो वसे जनो अयम् जमस्यो देवस्यो न दण्डभङ्गः कुतस्यो नार्षे श्रुतो पूर्वमासीत् जमस्यो देवस्यो न दण्डभङ्गः कुतस्यो नार्षे श्रुतो पूर्व आसीत् एतत् मुने वृष्यति लोकसंशयं न हि त्वदन्नो इति मे विनिश्चितम् श्री सुकुवाच भगवत्पुरुषै राजन् जाम्यः प्रतिहतोद्यमः पतिं विज्ञापयामासुर् यमं संयमनि पतिं श्रीयमदूताऊचु कति सन्ति हो शस्तारो जीवो लोकस्य वै प्रभो त्वयि विद्यं कुर्वतु कर्म फलाभिव्यक्तिहेतवः यदीशोर्बहवो लोके शस्तारो दण्डधारिणः कस्योषात्त्वं न वा कस्यो मृत्युश्चामृतमेव वा श्रीजमदूता ऊचुः कति सन्ति हो शस्तारो जीवलोकस्य वै प्रभु त्रयि विद्धं कुर्वतः कर्म फलाभिव्यक्तिहेतवः यदीशोर्बहवो लोके शस्तारो दण्डधारिणः कस्योषात्त्वं न वा कस्यो मृत्युश्चामृतमेव वा किन्तु शास्त्रे बहुत्वे स्यात् बहूनाम् इहो कर्मिणां शास्त्रित्वम् उपचारहि यथा मण्डलवर्तिनाम् अतस्त्वम् एको भूतानां सेश्वराणाम् अधीश्वरः शास्त्रादण्डधरो नेणां शुभाशुभो विवेचनः तस्यो ते विहितो दण्डो न लोके वर्तते अधुना चतुर्भिरद्भुतैः सिद्धैराज्ञा ते विप्रलम्भिता तस्यो ते विहितो दण्डो न लोके वर्तते अधुना चतुर्भिरद्भुतैः सिद्धैराज्ञा ते विप्रलम्भिता नियमानं तवादेशाद् अस्माभिर्यतुना गृहाणो व्यमोचयन् पातकीनां छित्त्वा पाशानो प्रहस्यते तांस्ते वेदितुम् इच्छामो यदि नो मन्नसे क्षमं नारायणेति अविहिते माभैरित्या आजजुर्दुतं त्वांस्ते वेदितुम् इच्छामो यदि नो मन्नसे क्षमं नारायणेति अविहिते माभैरित्याजुर्दुतं त्वांस्ते वेदितुम् इच्छामो यदि नो मन्नसे क्षमं नारायणेति अवीते मा भै रित्ता आजजूर्दुतं श्रीभद्रायणी उवाच इति देवः स्व आपृष्टः प्रजासंयमनो यमः प्रीतः स्वदूतानो प्रत्याहो स्मरन् पदाम्बुजं हरेः श्रीजमवाचो परो मदन्यो जगतः तस्तुश्च ओतं प्रोतं
पटो पटोवत यत्र विश्वंसि जमुवाच परो परो मदन्यो जगतः तस्तुश्च ऊतं प्रोतं बटवत् यत्र विश्वं तदंशतो अशो स्थिति जन्मनाशा नश्योतो वत्यस्व भासे चलोकः जो नाम भीर बाची जनम निजायम बदनाति तंत्रामी वो दाम भीर्गा जस्मै बलिम तो इमे नामो कर्मो निबंधो बध्याश्चकिता बहन्ति अहम महेंद्रो निरीति प्रचेता अहम महेंद्रो निरीति अहम महेंद्रो अहम महेंद्रो निरीति प्रचेता सोमो अग्निरीशो भवनो विरिंचि आदित्यो विशेबसवो अथो साध्या मरुदगणा रुद्रगणः शौसिद्धः अन्ये च ये विश्वसृजो अमरीशा भृग्वादयो अस्पृष्टो रजःस्तमस्का यस्य हितं न विदुः पृष्टो मायाः सत्तो प्रधाना योऽपी किं ततो अन्ये जङ्गुई न गोभिर्मनसा अशुभिर्वा हृदा गीरा वा अशुभृतो विचक्षते आत्मानम् अन्तर्हृदि आत्मानम् अन्तर्हृदि संतमात्मनम् चक्षुर्यथैवाक्रीतयोः स्ततः परम् तस्यात्मो तन्त्रस्य हरेरधीशीतुः परस्यो मायाधिपतेर्महात्मनः प्रायेण दूता इहो वै मनोहराश्चरन्ति प्रायेण दूता इहो वै मनोहराश्चरन्ति तद्रूपगुणस्वभावः तस्यात्मतन्त्रस्य हरेरधीशीतुः परस्यो मायाधिपतेर्महात्मनः प्रायेण दूता इहो वै मनोहराश्चरन्ति तद्रूपगुणस्वभावः भूतानि विष्णुः सुरपूजितानि दुर्दर्शो लिंगानि महाद्भूतानि भूतानि विष्णुः सुरपूजितानि दुर्दर्शो लिंगानि महाद्भूतानि रक्षन्ति तद्भक्तिमतः परिभ्यो मत्तश्च मर्तानथो सर्वतश्च धर्मं तु साक्षात् भगवत् प्रणीतं न वै विदुर्ऋषयो नापि देवः न सिद्धमोक्षा असुरा मनुषः कूतो नो विद्वाद्धरुश्चरणादयोः स्वयंभूर्नारदो शम्भुः कुमारः कपिलो मनुः प्रह्लादजनको भीष्म बलिर्वैयासकिर्वयं द्वादशैतबीजानीमो धर्मं भगवतं भटा गुह्यं विशुद्धं दुर्बोधं जङ्ज्ञातामृतमश्नुते एतावनेव लोके अस्मिन् पुंसां धर्मः परः श्रुतः भक्तियोगो भगवति तन्नाम गुणादिभिः नामोच्चारणमाहात्म्यं हरिः पश्यतु पुत्रकः अजामिलोपि जेनैव मृत्युपाशात् विमोच्यत नामोच्चारणमाहात्म्यं हरिः पश्यत पुत्रकः अजामिलोपि जेनैव मृत्युपाशादमुच्यत एतावत् आलम् अघो निर्हरणाय पुंसां संकीर्तनं भगवतो गुणकर्म नाम्नां विकृशो पुत्रं भगवान् यद् अजामिलोपि नारायणेति म्रियमानो इयानो मुक्तिम् प्रायेण वेदो तदीदं न महाजनो अयं देव्या विमोहितं मतिर्वतु माययालं प्रायेण वेदो तदीदं न महाजनो अयं देव्या विमोहितमतिर्वतु माययालं तयां जडीकृतमतिर्मधुपुष्पितायं वैतानिके महति कर्मणि युज्यमानः
एवं विमिशो सुधियो भगवती अनंते सर्वात्मना विदधते सर्वात्मना विदधते खोलु भावयोगम ते मे न दंडम अर्हन्ति अथो यदि अमीषां सात्पातकं तदपि हन्ति उरुगायुवादः एवं विमिशो सुधियो भगवती अनन्ते सर्वात्मना विदधते खलु भावयोगं न मे एवं विमिशो सुधियो भगवती अनन्ते सर्वात्मना विदधते खलु भावयोगं ते मे न दण्डम् अर्हन्ति अथो यद्यमीषां स्वात्पातकं तदपि हन्तूरुगायुवादः ते देवो सिद्धो परिगीतो पवित्रो गाथा जे साधवः समदृशो भगवत्प्रपन्नः तानो नु उपोषीदतु हरेर्गदयाभिगुप्तानो नैषां वयं न च वयः प्रभो वामदण्डे तानो अनयद्धमसतो तानानयद्धमसतो तानानयद्धमसतो विमुखानो मुकुन्दपदारविन्द मकरन्दरसाद् अजस्रं निष्किञ्चनै परभंशकूलैरस् रसङ्गैर्जुष्टाद् गृहे निरयवत्मनि बद्धतिष्णान् जिह्वानभक्तिभगवद्गुणनामधेयं चेतश्च न स्मरति तच्चरणारविन्दं कृष्णायो नो नमति यच्छिरो एकदापि त्वं तानामयद्धमसतो अक्रीत विष्णुकृत्वां तत्क्षमतां स भगवान् पुरुषः पुराण नारायण स पुरुषैर्जद् असत्कृतं न सानाम् अहो न विदुषां रोचिताञ्जलीनां खान्तिर्गरीयसी नमः पुरुषाय भुम्ने तानानयद्धमसतो विमुखान् मुकुन्दपदारविन्दमकरन्दोरसाद् अजस्रं निष्किञ्चनैः परभंशकूलैरसङ्गैर्जुष्टात् गृहे निरयवत्मनि बद्धतिष्णान् जिह्वानभक्तिभगवद्गुणनामधेयं चेतश्च न स्मरति तच्चरणारविन्दं कृष्णायो न नमति यच्छीर एकोदापि तानामनयद्धमसतो अकृतो विष्णुकृत्वान् त्वत्क्षम्यतां स भगवान् पुरुषः पुराणो नारायणः स पुरुषैर्जदसत्कृतं न सानामहो न विदुषां रचिताञ्जलीनां ख्यान्तिर्गरीयसी नमः पुरुषायो भुवने तस्मात् सङ्कीर्तनं विष्णोर्जगतमङ्गलमङ्गसां महतामोऽपि कौरव्यो विद्वैकान्तिको निष्कृतं सिन्नतां गृणतां बिरजानि उद्दामानि हरिर्मुः यथासु यातया भक्त्या शुद्धेत् आत्मा व्रतादिभिः कृष्णाङ्घ्रिपद्मो मधुलीळो न पुनर्विसृष्टमायागुणेषु रमते वृजिनावहेषु अन्यस्तु कामो हतो आत्मोरजः प्रमास्तुर्मिहेत कर्म यत एषो रजः पुनस्वात् कृष्णाङ्घ्रिपद्मो मधुलीळो न पुनर्विसृष्टमायागुणेषु रमते वृजिनावहेषु अथो श्रीमद्भागवजी महापुराण परमहंसा संहितायां वैयासिक्यां षष्ठस्कन्धे चतुर्थोऽध्यायः प्रारम्भः श्रीरजोवाच देवासुरणीनां सर्गो नागानां मृगपक्षिणां सामासिकहस्तया प्रोक्तो यस्तु स्वयम्भुवि अन्तरे तस्यैव व्यासम् इच्छामि ज्ञातुं ते भगवन् यथा
अनुसर्गम जया शक्त्या ससर्ज भगवान परः शिशुतवाच इति संप्रश्नमाकर्णो राजर्षिर्भद्रायणी प्रतिनन्दो महायोगी जगादो मुनिषत्तमः शिशुकुवाच जदा प्रचेतसः पुत्रा दशो प्राचीनबर्हिषः अम्बः समुद्रात् उन्मगना ददृशूर्गां द्रुमैर्वृतं द्रुमेभ्यो क्रुद्धो मानस्ते तपो दीपितमन्नवः मुखोतो वायुम् अग्निं च सश्रियुस्तद्धिदक्षया ताभ्यां निर्दग्धमानानां स्थानुपलभ्यो कुरुद्वः राजोवाच महानो सोमो मन्युं प्रशमयन इव मा द्रुमेभ्यो महाभागा दिनेभ्यो दग्धुम् अर्हत विभद्धैश्वो जूयं प्रजानं पतयोः श्रितः मा द्रुमेभ्यो महाभागा दिनेभ्यो दग्धुम् अर्हत विवर्धयिष्वो जूयं प्रजानं पतयो श्रितः अहो प्रजापतिपतिर्भगवान् हरिरब्बयो वनस्पतिनोषधिश्च ससज्जोर्जमीषं विभुः अहो प्रजापति पतिर्भगवानो हरिरब्बयोः वनस्पतिनो औषधिश्च ससज्जोर्जयिमीशं विभुः अहो प्रजापति पतिर्भगवानो हरिरब्बयोः वनस्पतिनो औषधिश्च ससज्जोर्जयिमीशं विभुः अहो प्रजापति पतिर्भगवानो हरिरब्बयोः वनस्पतिनो औषधिश्च ससज्जोर्जयिष्वं विभुः अहो प्रजापति पतिर्भगवानो हरिरब्बयोः वनस्पतिनो औषधिश्च ससज्जोर्जयिष्वं विभुः अहो प्रजापति पतिर्भगवानो हरिरब्बयोः वनस्पतिनो औषधिश्च ससज्जोर्जयिमीशं विभुः अहो प्रजापति पतिर्भगवानो हरिरब्बयोः वनस्पतिनो औषधिश्च ससज्जोर्जयिमीशं विभुः अन्यं चराणाम् अचरा अन्यं चराणाम् अचरा हि अपदः पदचारिणम् अहंत्या हस्तयुक्तानां द्विपदाञ्च चतुष्पदः जूयं च पित्रान्याद्दिष्टा देवदेवेण चानगा प्रजासर्गायो हि कथं वृक्षानो निर्दग्धुम् अर्हत आतिष्ठो सतां मार्गं कूपं जच्छतो दीपितं पित्रा पितामहेनापि जुष्टम्ब प्रोपितामहे तूकानं पितरौ बन्धुदृशः पक्षः स्त्रियापतिः तूकानं पितरौ बन्धुदृशः पक्षः स्त्रियापतिः तूकानं पितरौ बन्धुदृशः पक्षः स्त्रियापतिः पतिः प्रजानां भिक्षूनां गृह्यो ज्ञानां बुधः सुहृत् अन्तर्देहेषु भूतानां आत्मास्ते हरिरीश्वरः सर्वो तद्धिष्णं मिक्षोध्वमेव वस्तोषितो हि असौ अन्तर्देहेषु भूतानां आत्मास्ते हरिरीश्वरः सर्वं तद्धिष्णं मिक्षोध्वमेव वस्तोषितो हि असौ
अंतर देहेशु भूतानम आत्मास्ति हरिरीश्वरः सर्वं तद् धिष्णम मिक्षद्धमेव वस्तुषितो हि असो या समुत्पोतितं देहे आकाशात् मन्नुमुल्वनम् आत्मो जिज्ञासया जच्छेत् स गुणान् अतिवर्तते अलम् दग्धैर्द्रुमैर्दीनै खलानम् शिवमस्तु बार्खी हि एषा बरा कन्या बार्खी हि एषा बरा कन्या पतित्वे प्रतिगीहताम् इत्यामन्त्रो इति आमन्त्रो इत्यामन्त्रो बरारोहं कन्याम् अप्सरसिं निपु सोमो राजा जजौ दत्या ते धर्मोनु उपोजे मिरे तेभ्योस्तस्यां समभवद्दक्षो तेभ्यो तस्यां समभवद्दक्षः प्रचेतसः किल जसो प्रजा विसर्गेण लोका आपूरिताश्रयो यथा ससर्जो भूतानि दक्षो दुहित्रिवत्सलः रेतसा मनसा चैव मनमावोहितः शृणुहो यथा ससर्जो भूतानि दक्षो दुहित्रिवत्सलः रेतसा मनसा चैव तन्माम् अवहितः शृणु यथा ससर्जो भूतानि दक्षो दुहित्रिवत्सलः रेतसा मनसा चैव मामावोहितः शृणु मनसैवाश्रियत्पूर्वं प्रजापतिरिमः प्रजः देवासुरमनस्वादीनो नभस्थलो जलौकसः तं बृंहीतो मालक्षो प्रजासर्गं प्रजापतिः बिन्दो पदानुपव्रजो सोऽचरद्दुष्परं तपः तत्राघोमर्षणं नामो तीर्थं पापोहरं परम् उपोस्पृश्वानुशवनं तपसा अतोषयद् हरिम् अस्तौषिद्हंसो गुह्येण भगवन्तम् अधोक्षयं तुभ्यं तदभिधा स्वामी कश्यातुष्यद्यथा हरिः श्री प्रजापतिरुवाच नमो पारायाति श्री प्रजापतिरुवाच नमः परायातीथानुभूतये गुणत्रयाभासो निमित्तो बन्धवे अदृष्टधाम्ने गुणतत्त्वबुद्धिभिर्निवृतमाना बोधये स्वयंभवे स्वयंभुवे न यस्सो सख्यं पुरुषो अवैति चक्षुः सखावसन् संवोषतो पुरेऽस्मिन् गुणो यथा गुणीनो व्यक्तोदृष्टे तस्मै महेशायो नमस्करोमि देहो असौ अक्षामनवो भूतो मात्रा नात्मानं मन्नंचो भीदुः परम यत् सर्वं पुमानो वेदो गुणांशो तजज्ञो न वेदो सर्वज्ञमनन्तमीडे जदोपुरामो मनसो जदोपुरादो जदोपुरामो मनसो नामरूपरूपस्य जदोपुरामो मनसो नामरूपरूपस्य दृष्टश्रुतिसंप्रमोषात् यति केवलया स्वसंस्थया हंसायु तस्मै शुचिसद्मने नमः मनसीन अन्तर्हृदि संनिवेशितं स्वशक्तिभिर्नवोभिश्च त्रिविधभिः
मनोसीन अंतर्हृदि संनिवेशितं स्वशक्तिभिर् नवोभिश्च त्रिविद त्रिविदभि बन्निं यथा दारुणी पञ्चादशं मनीषया निष्कर्षन्ति गुरं सवै ममाशेषो विशेषो सवै ममाशेषो विशेषो माया निषेधो निर्वाण सुखानुभूतिः स सर्वो नाम स च विश्वरूपः प्रसीदताम् अनिरुक्तात्मशक्तिः यज्जद् निरुक्तं वचसा निरूपितं धियाक्षोभिर्वा मनोषतो यस्सु मा भूत् स्वरूपं गुणोरूपं हि तत्त्वत् स वै गुणापायो विसर्गो लक्षणः यस्मिन् यतो जेनो च यस्सो यस्मै यद्यो यथा कुरुते कार्यत् कर्यते च परा अवरेषां परमं प्राक् परावरेषां परमं प्राक् प्रसिद्धं तद्ब्रह्म तद्हेतुरनन्नोदेशकम् यस्मिन् यतो येनो च यस्सो यस्मै यद्यो यथा कुरुते कार्यते च परावरेषां परमं प्राक् प्रसिद्धं तद्ब्रह्म तद्हेतुरनन्नोदेकं यच्छक्तयो वदतां मदिनां वै विवादसंवादो भुवो भवन्ति कुर्वन्ति चैषां मुहुरात्ममोहं तस्मै नमो अनन्तगुणाय भुम्ने अस्ति अस्ति इति नास्ति इति अस्ति इति नास्ति इति अस्ति इति नास्ति इति च वस्तु निश्चयो रेका रेकस्तयोर् भिन्न विरुद्धो धर्मणः अवेक्षितं किञ्चन जोगो संशयो समं परं हि अनुकूलं बृहत्तत् जो अनुग्रहार्थं भजतां पादमूलो पादमूलम् अनामरूपो भगवानन्तः जो अनुग्रहार्थं भजतां पादमूलम् अनामो रूपो भगवान अनंतः नामानि रूपानि च जन्मो कर्म भीर भेजे स्वमयं परमः प्रसीदतु या प्रकृतेर ज्ञानो पथैर जनानं यथासायं देहो गतो विभाति यथा अनिलः पार्थिवम् आश्रिते गुणं स ईश्वरो मे कुरुतां मनोरथम् श्रीसुकुवाच इति स्तुतः संस्तुवतः स प्रसीन्न अघमर्षणे प्रादुरासीत् कुरु श्रेष्ठो भगवान् भक्तवत्सलः कृतोपादः सुपर्णांसे प्रलम्बाष्टो महाभुजः शङ्खचक्रासि चरमेषु धनुः पाशो गदाधरः पीतो वासा घनश्यामः प्रसन्नो वदने क्षणः वनमाला निबीताङ्गो लसत्सिवसौ कौस्तुभं महाकिरीटकटकः स्फुरत् मकरकुण्डलः काञ्ची अङ्गुलीयबलयो नुपुराङ्गदौ भूषितः त्रैलोक्यमोहनं रूपं बिभ्रत्तिभुवनेश्वरः ततु त्रिभुवने त्रैलोक्यमोहनं रूपं बिभ्रत्तिभुवनेश्वरः त्रैलोक्यमोहनं रूपं बिभ्रत्तिभुवनेश्वरः व्रीतो नारदो नन्दाद्वै पार्षदै सुरो यूथपै स्तूयमानो अनुगायद्भि सिद्धो गन्धर्वचारणै रूपं तत् महदाश्चर्यं
विचक्षागत साध्यसः स्तुयोमानो अनुगायद्वि सिद्धो गंधर्वोच्चारणै रूपं तत् महदाश्चर्यं विचक्षा आगत साध्यसः ननामो दंडवद् भूमौ प्रहिष्टात्मा प्रजापतिः नोदीरो यितुम् असकन तीव्रया मुदा ननामो दंडवद् भूमौ प्रहिष्टात्मा प्रजापतिः न किञ्चिन्न उदीरयितुम् अशकत् तीव्रया मुदा ननामो दंडवद् भूमौ प्रहिष्टात्मा प्रजापतिः न किञ्चिन्न उदीरयितुम् अशकत् तीव्रया मुदा आपूरितमनोद्वारैर् हृदिन्न इव निर्झरै त्वं यथावनतं प्रोक्तं प्रजाक्यामं प्रजापतिं चित्तज्ञो सर्वभूतानां इदम् आहो जनार्दनः भगवान् वाचो प्रचेतसो महाभागो संसिद्धस्तपसा भवान् यच्छुद्धया मत्परया मयि भावं परं गतः अस्ति इति नास्ति इति च वस्तु निश्चयोरेकस्तयोर्भिन्नो विरुद्धधर्मिणो अवेक्षितं किञ्चिन्न योगो संक्षयोः समं परं हि अनुकूलं बृहत्वत् यो अनुगृहातं भजतां पादमूलम् अनामरूपो भगवान् अनन्तः नमानि रूपाणि च जन्म कर्मभिर्भेजे स्व मह्यं परमः प्रसीदतु य प्राकीत्वैर्ज्ञानोपथैर्जनानं यथा स्वयं देहोगतो विभाति यथा अनिलः प्रतिवाश्रिते गुणं स ईश्वरो मे कुरुतां मनोरथं श्रीसुकवाच इति स्थूतः संस्तुवतः स तस्मिन् अगमर्षणे प्रादुरासीत् कुरुश्रेष्ठ भगवान् भक्तवत्सलः कृतोपादः सुपर्णांसि प्रलम्ब्याष्टो महाभुजः शङ्कोचक्रासि चरमेषु धनुः पाशो गदाधरः प्रीतो वासा घनश्यामः प्रसन्नो भदनेक्षणः वनोमाली निवीताङ्गो लषत्सि वत्सकौस्तवः महाकिरीटो कटोको स्फुरत् मकरो कुण्डलं काञ्ची अङ्गुलीयवलयो नुपुराङ्गोदभूषितः त्रैलोक्यो मोहनं रूपं बिभ्रत्तिभुवनेश्वरः ब्रीतो नारदो नन्द्याड्यै पार्षदे सूरोजूथपै स्तूयमानो हि अनुगायद्भिः सिद्धो गन्धर्वोच्चारणै रूपं तत् महदाश्चर्यं विचक्षागतसद्दशः ननामो दण्डवद् भूमौ प्रहिष्ट्वात्मा प्रजापतिः न किञ्चिन्न उदीरयितुम् अशकत् तीव्रया मुदा आपूरितमनोद्वारैर्हृदिन्न इव निर्झरै त्वं यथावनतं भक्त्यं प्रजाकामं प्रजापतिं चित्तज्ञो सर्वभूतानां इदम् आहो जनार्दनस्य भगवान् वाचो प्रचेतस महाभागो संसिद्धस्तपसा भवान् यच्छ्रद्धया मत्परया मयि भावं परं गतः प्रीतो अहं ते प्रजानातो यत्ते अशोदबृह्मणं तपः ममैषो कामो भूतानं यद्भूयासूर्विभूतयोः ब्रह्मा भवो भवन्तश्च मनवो विभूतेश्वरः विभूतयो मम हि एता भूतानां
भूति हेतवः तपो मे हृदयं ब्रह्म स्तनोर्विद्वाक्रियाकृतिः अज्ञानी क्रतवो जाता धर्मो आत्मा सवः सुरः अहोमेवासोमेवाग्रे नान्यत् किञ्चिदन्तरं बहि संज्ञानमात्रमव्यक्तं प्रसुप्तमिव विश्वतः मयि अनन्तो गुणे अनन्ते गुणोतो गुणविग्रह यदासीत् यतो एवाद्यो स्वयंभुवः समभूत अजः स वै यदा महादेवो ममो बीर्जोपो बृंहितः मेने खलु मीवात्मनम् उद्दतः सर्गो कर्मणि अथो मे अभिहितो देवस्तपो अतपतो दारुणं नवो विसृज्यतो जुष्मानो जेनादौ असृजत् विभुः एषा पञ्चजन्यस्वाङ्गो दुहिता वै प्रजापतिः अस्निग्नि नामो पत्नीत्वे प्रजेश प्रतिगीहतां मिथुनो व्यप्पायुधर्मस्त्वं प्रजासर्गमिमां पुनः मिथुनो व्यप्पायुधर्मीणं भूरिशो भावयिष्यसि तत्तु अधस्तात् प्रजाः सर्वा मिथुने भूय मायया मदीयया भविष्यन्ति हरिष्यन्ति च मे बलिं सुकुवाच इत्युक्ता मीशतहस्तस्यो भगवानो विश्वभावनः स्वप्नोपो लब्ध्यार्थो इव तत्रैवान्तर्दधे हरिः इति श्रीमद्भागवत महापुर परमहंस संहितायां वैया शिक्षां षष्ठस्कन्धे हंसो गुह्यस्तवो नाम चतुर्थ उद्यायः समाप्तः अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां वैया शिक्षां षष्ठस्कन्धे पंचमो उद्यायः प्रारंभः श्री सुकुवाच तस्यां स पञ्चजन्यां वै विष्णुमायोपबृंहितः हर्यासो संज्ञानजूतं पुत्रानु अजयनत् विभुः अपृथक् धर्मो शीलास्ते सर्वे दाक्षायणान्निपो पित्रा प्रोक्ता प्रजासर्गे प्रतीचिं प्रजजोर्दिशं तत्रो नारायणसरहस्तीर्थम् सिंधु समुद्रयोः संगमो यत्रो सुमहद्मुनि सिद्धो निषेवितं तदुपोस्पर्शनाद एव निर्धूतो अमलाशयः धर्मे परमहंसे च प्रोत्पन्नो मतयो अपि उत तेपिरे तपो एवोग्रं पित्रा आदेशेन यन्त्रितः प्रजा बिभ्रद्वये यत्तानो देवर्षिस्तानो ददर्शः उवाचो चाथो हर्यास्या कथं स्रक्षथो वै प्रजा उवाचो चाथो हर्यास्या कथं स्रक्षथो वै प्रजाः उवाचो चाथो हर्यासः कथं स्रक्षथो वै प्रजाः अदृष्ट्वान्तं भुवोजूयं बालिशावतो पालकः तथैक पुरुषं राष्ट्रं बीलं चादृष्टो निर्गमं बहुरूपां स्त्रियं चापि पुमांसं पुंश्चालिपतिं तथैको पुरुषं राष्ट्रं
तसैको तथैको पुरुषम राष्ट्रम बीलम चादृष्टो निर्गमम बहुरूपां स्त्रियम चापि पुमांसम पुंसालीपतिम नदीम नदीम उभयतु नदीम उभयतु बाहम नदी उभयतु बाहम पंचो पंचाद्भूतं गृहं कश्चिद् हंसं चित्रो कथं खौरो खौरपव्यं स्वयं भ्रमि भ्रमि कथं सपितुर् आदेशा आदेशं कथं सपितुर् आदेशं अविद्यांशो विपश्चितः अनुरूपं अभिज्ञायो अहो सर्गं करिष्वथो तन्निशम्यातो हर्यस्वा तन्निशम्यातो हर्यस्वा उत्पत्ति उत्पत्ति कम मनीषया वाचः कुटस्तु देवर्षिः स्वयं विमामृषुर्धिया भूक्षेत्रं जीवसंज्ञं भूक्षेत्रं जीवसंज्ञं जद अनादि निजबन्धनम् अदृष्ट्वा तस्यो निर्वाणं किम् किम असत् कर्म भवेत् एको एवेश्वरस्तुर्यो भगवान साश्रयो परः त्वम् अदृष्ट्वा अभवं पुंसः किम असत् कर्म भवेत् पुमानो नैवैति तद्गत्वा बीलसर्गं गतो यथा प्रत्यग्धामा विदो उहो किम असत्कर्म भवेत् नाना रूपात्मनो बुद्धिः स्वैरीनि इव गुणान्वितः नाना रूपात्मनो बुद्धिः स्वैरीनि इव गुणान्वितः नाना रूपात्मनो बुद्धिः नाना रूपात्मनो बुद्धिः स्वैरिन्नि बो गुणान्विता नाना रूपात्मनो बुद्धिः स्वैरिनि इवो गुणान्विता तन्निष्ठाम् अगतस्येह किमसत् कर्म भवेत् तत्संगो भ्रंशित्वैश्वर्यं संसरन्तं कुभार्जवत् तद्गतिरवदस्येह किमसत् कर्म भवेत् तत्संगो भ्रंशित्वैश्वर्यं संसरन्तं कुभार्जवत् तत्संगो भ्रंशित्वैश्वर्यं संसरन्तं कुभार्जवत् तद्गोतिरभिदस्येह किम् असत्कर्म भवेत् सृष्टोऽपयकरिं मायां सृष्टोऽपयकरिं मायां सृष्टोऽपयकरिं मायां बेला कूलान्तो बेगितं मत्तस्यो तम अभिज्ञस्यो किमसत्कर्म भवेत् सृष्टोऽपयकरिं मायां बेलाकूलान्तो बेगितं मत्तस्यो तम अभिज्ञस्यो किम असत्कर्म भवेत् पञ्चोविंशतितत्यानां पुरुषो अद्भुतदर्पणः आध्यातम् अबुदस्येह किमसत्कर्म भवेत् ऐश्वरम् शस्त्रो मुसृज्यो
ऐश्वरम शास्त्रमुत्सृज्यो बन्धो मोक्षानु दर्शनम विविक्तो पदम आज्ञायो किमसत्कर्म भीर्भवेत् कालोचक्रम भ्रमितिक्नम कालोचक्रम भ्रमितिक्नम सर्वं निष्कर्षयत् जगत् कालोचक्रम भ्रमितिक्नम सर्वं निष्कर्षयत् जगत् स्वतंत्रम अबोधस्य किमसत्कर्म भीर्भवेत् शास्त्रस्य प्रीतुर आदेशम जो न वेदो निवर्तकम कथम तदनुरूपायो गुणो विश्रम्भुपाक्रमेत् शास्त्रस्य प्रीतुर आदेशात् जो न वेदो निवर्तकम कथम तदनुरूपायो गुणो विश्रम्भि उपक्रमेत् इति व्यवोषित राजन हर्यासा एकोचित सह प्रजुयुक्त प्रजुयुस्वम परिक्रम पंचानम अनिवर्त अनिवर्तनम सर्वब्रह्मोनि निर्भातो ऋषि केशो पादांबुजे अखंडम चित्यम आवेशो लोकानु अनुश्चरित मुनिः नाशम निशम्मो पुत्रानम नारदाच्छीलो शालिनम नाशम निशम्मो पुत्रानम नारदाच्छीलो शालिनम अन्यत्तपदक सोचन सुप्रजस्त्वं सुचाम पदम सभुयः पंचजन्यायाम अजेन परिशान्तितः पुत्रानो अजनयत् दक्षः सबलाशानो सहस्रीनः ते च पित्रा समादिष्टा प्रजा सर्गे धृतव्रतः नारायण सरोजगमूर यत्रो सिद्धः सपूर्वजः तदुपस्पर्शनाद् एव विनिर्धूत अमलाशयः जपन्तो ब्रह्मपरमं ते पुस्तत्र महत्तपः अवभक्षा कतिचित् मासानो कतिचित् वायुभोजोणः आराधयन् मन्त्रो इमम् अभ्यस्तन्तो इडस्पतिम् आराधयन् मन्त्रम् इमम् अभ्यसन्त्यो इडस्पतिम् ॐ नमो नारायणाय पुरुषाय महात्मने ॐ नमो नारायणाय पुरुषाय महात्मने विशुद्ध सत्तो धृष्णाय महाअहंसाय धीमहि इति तानोपि राजेन्द्रो प्रजासर्गो धियो मुनिः उपेत्तो नारदः प्राहो वाचः कुटानि पूर्ववत् दक्षायणः संशृणुतो गदतु निगमं मम अन्निच्छतानुपदवीं भर्तॄणां प्रयाणं भ्राता जो अनुतिष्ठति धर्मवित् सपुण्यो बन्धुः पुरुषो मरुद्भिः सह मोदते एतावत् उक्ता प्रजजौ नारदो अमोघदर्शनः तेयोऽपि च अन्नगमन मार्गं भ्रातॄणाम् एव मारीच सदृचीनं प्रतीचीनं परश्वानुपथं गता नाद्यापि ते निवर्तन्ते पश्चिमा जामिनीरिव एतस्मिन् कालो उत्पातानो बहून पश्यन प्रजापतिः पूर्ववद् नारदकृतं पुत्रो नाशम् उपाश्रणत् चुक्रोधो नारदायसौ
चुक्रोधो नारदायसौ पुत्रशोक विमूर्छितः देवर्षिम् उपलभ्यम् आहो देवर्षिम् उपलभ्याहो रोषाद् रोषाद् विस्फुरिताधरः सिदक्षवाच अहो असाधु साधूनां साधुलिङ्गेन नष्टया सिदक्षवाच अहो असाधो साधूनां साधुलिङ्गेन नष्टया असाधो असाधो कार्यर अर्वकानं भिक्षोर मार्गः प्रदर्शितः रीनै स्त्रीभिरमुक्त्यानं रीनै रीनै स्त्रीभिरमुक्त्यानं अमीमांसितं कर्मानं विघातः श्रेयसः पापो लोकयोरुभयो कृतः एवं त्वं निरनुक्रोशो बालानं मतिभिर्हरेः एवं त्वं निरनुक्रोशो बालानं मतिभिर्हरेः एवं त्वं निरनुक्रोशो बालानं मतिभिर्हरेः पार्षोदो मध्ये चरसि जसोहा निरपत्रपः नोनु भागवता नित्यं भूतानुग्रहकातुरः रीते त्वं सौहृदग्नं रीते त्वं सौहृदग्नं वैकिङ्करम् अवैरिणां नोनु भागवता नित्यं भूतानुग्रहकातुरः रीते त्वं सौहृदग्नं वैरंकरम् अवैरिणां नेत्वं पुंसां विरागः स्वात्तया केवलीनां मृषा मन्नसे जदुपोषमं स्नेहोपासो निकृन्तनम् नानुभूयो न जानाति पुमानो विषयो तीक्ष्णतां निर्विद्यते स्वयं तस्मात् न तथा भिन्नधिपरि नानुभूयो न जानाति पुमानो विषयो तीक्ष्णतां निर्विद्यते स्वयं तस्मात् न तथा भिन्नधिपरि जन्यस्त्वं कर्तुमध्यानं साधूनां गृहमेधिनां कृतवान् असि दुर्मार्षं विप्रियं तव मर्षितं त्वं तु अकृतेन जन्यस्त्वं अभद्रम् अचर पुनः त्वं तु अकृतेन जन्यस्त्वं अभद्रम् अचरः पुनः तस्मात् लोकेषु ते मूढ न भवेद् भ्रमतः पदं शिशुकुवाच प्रतिजग्राहो तद्बाणं नारदः साधुसन्मतः एतावन् साधुवाद हि तितिक्षेतेश्वरो स्वयं शिशुकुवाच प्रतिजग्राहो तद्बाणं नारदः साधुसन्मतः एतावन् साधवो हि तितिक्षेतेश्वरो स्वयम् इति श्रीमद्भागवते महापुराणे परमहंससंहितायां भय्याशिक्षां षष्ठस्कन्धे नरोदोशापो पञ्चमोऽध्यायः समाप्तः अथो श्रीमद्भागवते महापुराणे परमहंससंहितायां भय्याशिक्षां षष्ठस्कन्धे षष्ठोऽध्यायः प्रारम्भः शिशुकुवाच ततो प्रचेतसो अस्निक्नाम अमुनीतः स्वयंभुवा स्वस्तिं संजनयामासो दुहित्रिः पितृवत्सलः दशो धर्मायो कायाद्दाद्दिषटो त्रिनवो चेन्द्रवे
भूतान भूतांग्रीरो क्रीशाशेभ्यो देदे तार्ख्यायो चापरः दशो धर्मायो कायाद्दा कायाद्दा दिशतो त्रिनवो चेन्द्रवे भूतांगीर क्रीशाशेभ्यो देदे तार्ख्यायो चापरः नामो धियानि अमुस्याम त्वं स्वापत्न्यानां च मे श्रृणु जासाम प्रसूति प्रसवैर् लोका आपुरीतास्त्रयोः भानु लंब्या ककूद जामीर विश्वा साध्या मरुत्पति बोशूर मुहूर्ता संकल्प्या धर्मपत्नो सुतानुसीनु भानस्तु देवो ऋषभो इंद्रो सेनस्ततो निपो विद्दो तो आशित लंबा यहास्ततश्च स्तनयत्नवः स्तनयत्नवः ककूदः संकोटहस्तस्यो कीकटहस्तनयो ततः भूवो दुर्गानि जमेयः सर्गो नन्दितहस्ततो अभवत् मरुत्वांश्च जयन्तश्च मरुत्वत्वा बभूवतु जयन्तो वासुदेवांशो उपेन्द्रो इति जं विदुः मुहूर्तिका देवोगना मुहूर्ताश्चो जगिरे जेवै फलं प्रयोच्छति भूतानं सस कालजम् संकल्पायन्तु संकल्पः कामः संकल्पजश्रितः संकल्पयास्तु संकल्पः कामः संकल्पजः श्रितुः वशोभो अष्टौ वशो पुत्रास्तेषां नामानि मे श्रृणु द्रोणः प्राणो ध्रुवो अर्को अग्निर् दोषो पास्तुर् विभावसुः द्रोणस्याभिमतिः पत्न्या हर्षशोको भयादयोः प्राणेशोज्जस्वती भार्या प्राणशोज्जस्वती भार्या सौ सहो आयु पुरोजवः ध्रुवस्यो भार्या धरणीरसूतो त्रिविधा पुरः अर्कस्यो वासना भार्या पुत्रः स्तर्षादयो श्रितः अग्निर्भार्या वासोर्धारा पुत्रा द्रुवीणो कादयोः स्कन्दश्चो कार्तिकापुत्रो जे विशाखादयस्ततः दोषस्यो शर्वरी पुत्रः शिशुमारुहरिः कला वास्तोरांगी रसी पुत्रो विश्वकर्मा कृतिपतिः ततो मनुश्चाक्षुषो अभूत् विशेषाध्या मनुसुतः विश्वावसुरसूतोषा बुष्टं रोचिषो मातपम् पंचो जामो अतो भूतानि जेनो जागृति कर्मसु स रूपासुतो भूतस्यो भार्या रुद्रांश्च कोटीशः रैवोतो अजो भवो भीमो वामो उग्रो वृषाकपिः अजैको पादो हि ब्रध्नो अजैको पादो हि ब्रध्नो बहुरूपो महानिति रुद्रशो पार्षदाश्चान्ने घोरः प्रेतो विनायकः प्रजापतिरङ्गीरसः स्वधा पत्नी पितृणाथो अथोर्वाङ्गीरसं वेदं पुत्रत्वे चाकरत्सति क्रीशाशो
क्रीशासो अर्चिसी क्रीशासो अर्चिसी भार्यायां धूमो केतुम अजीजनत धीशनायां वेदशिरो देवलं वयूनं वयूनं मनुं तार्खस्यो विनताक्रद्रु पतंगी जामिनीति च पतंगी अशूतो पतगानो पतंगी अशूत पतगानो जमीनी शलोभानथो सुपर्णासूतो गरुरम साक्षात् जगेशो वाहनम सूर्योशूत मनो रुंच सूर्योशूत मनु रुंच सूर्योशूत मनु सूर्योशूत मनु रुंच सूर्योशूत मनु अरुणंच मनु अरुणंच अरुणंच कद्रूर नागानो नेकसह सुपर्णासूत गरुरम साक्षात् जग्गेश वाहनम सूर्योशूत मनु अरुणंच कद्रूर नागानो नागानो अनेकसह आर कीर्तिकादीनी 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 नक्षत्रानिन दीनि अंधो कीर्तिकादीनी नक्षत्रानिन नक्षत्रानिंदो कीर्तिकादीनी कीर्तिकादीनी नक्षत्रानिंद्रो कीर्तिका कीर्तिकादीनी नक्षत्रानि इंदो पत्नस्तु भारत दक्षोशापात्सो अनपत्वस्तासु यक्षो गृहार्दितः पुनः पुनः प्रासाद्यो त्वं सोमः पुनः प्रासाद्यो त्वं सोमः कलाले विक्षयेदितः श्रीनु नामानि लोकानां मातॄणां शंकरानि च अथो कश्यपपत्नीनां यत् प्रसूतमीदं जगत् आदितीर्दीतीर् दनु काष्ठा आरिष्टा सूरसा इला मुनिः क्रोधो वशा धाम्रा सुरोभिः स्वरमः स्वरमात्तिमिः तीमेर्जादुगणः तीमेर्जादुगणा तीमेर्जादुगणा आसनो स्वापदः सुरमासुतः मुनिः क्रोधो वशात् ताम्रा सुरोभिः स्वरमात्तिमिः तीमेर्जादुगणा आसनो स्वापदः सुरमासुतः सुरोभिर्महिषा गावो ये च अन्ये दिशफा निपो ताम्रायाः शेनो गृद्धाद्या मुनेरप्सोरसंगनः दंदो शूकादयो सर्पा राजन क्रोधो वशात्मजः ईलया भूरुहा सर्वे जातु धानाश्चो सौरसः अरिष्टायास्तु गंधर्वः काष्ठायः दिशाफेतरः सूता दनोरेको षष्टिस्तेषां प्रधानिकानो शृणु दिमूर्धा दिमूर्धा संबर अरिष्टो हयोग्रीवो विभावसु हयो मुखः शंकुशिरः सर्वानु कोपीलो अरुण पुलोमा ब्रीशोर ब्रीशपर्वा पुलोमा ब्रीशपर्वा च एकोश्चक्रो अनुतापन धूम्रकेतो विरूपाक्षो विप्रोचितिश्च दुर्जयो सर्वानो सुप्रभां कन्याम उबाहो नमुची कील ब्रिशो पर्वां तु सर्मिष्ठायं जजातिर नाहुशो बलि वैशानरो सूतायाश्च चतस्र चारु दर्शनः उपोदानवि हयोशिरा पुलोमा कालका तथा उपोदानोविं हिरण्याक्षः क्रोतुर्हयोस्वी राम्निप पुलमां कालोक्यां च दे वैश्वानरसुते तूक
उपोजेमे अथो भगवानो उपोजेमे अथो भगवानो कश्यपो ब्रह्मोचोदितः पौलोमः कालो केयाश्च दानवा युद्धशालिनः तयोः षष्ठी सहस्राणि यज्ञाग्नास्ते पितुः पिता तयोः षष्ठी सहस्राणि यज्ञाग्नास्ते पितुः पिता जगानो सर्गतो राजन एको इन्दोप्रियंकरः विप्रोचितिः सिंहिकायं शतंचैकम् अजीजनत् राहु ज्येष्ठं क्रेतु शतं गृहस्थं य उपागतः अतः श्रूयतां वंशो जो आदितेर अनुपूर्वशः यत्रो नारायण देवः सांसेन अवतरत् विभुः विवस्वान् अर्यमा पूषा विवस्वान् अर्जमा पूषा त्रष्टाथो सविता भगः धाता विधाता वरुणो मित्रः शत्रु उरुक्रमः वैवस्वतः साध्यो देवं संज्ञासूतो वै मनुं मिथुनञ्च महाभागा जमं देवं जमी तथा स्वैवं भूताथो बड़ो वा नसतो शुशुभे भुवि विवस्वतः साध्यो देवं संज्ञासूत वै मनुं मिथुनञ्च महाभागा जमं देवं जमीं तथा स्वैवं भूत्वाथो बड़ो वा नासत्तो शुशुभे भुवि छाया शनिश्चरं लेभि सार्वर्णिञ्च मनुस्ततः कन्याञ्च तपतिं जावै ब्रवे संवरणं पतिं आर्यम्नो मातृका पत्नी तयश्चार्षणसुतः यत्रो वै मानुषी जातिर्ब्रह्मणा चोपकल्पिता पूषा अनुपत्यः पूषा अनुपत्यः पिष्टादो भग्नदन्तो अभवत्पुरा जो असौ दक्षायो कुपितं जहासो बिभ्रतद्वियः त्रष्टुर्दैत्वात्मजा भार्या रचना नाम कन्यका सन्निवेशस्तयोर्यज्ञे विश्वरूपश्च वीर्यवान् त्वं ब्रवीरे सूरगणः स्वाश्रियं दिशतामपि विमतेन परित्यक्ता गुरुन अङ्गिरसेन यत् त्वं ब्रवीरे सूरगणः स्वाश्रियं दिशतामपि विमतेन परित्यक्ता गुरुन अङ्गिरसेन यत् इति श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां षष्ठस्कन्धे दक्षो कन्यावंशो षष्ठोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां षष्ठस्कन्धे सप्तमोऽध्यायः प्रारम्भः। श्रीराजुवाचो कश्चो हेतः परित्यक्ता आचार्येन आत्मनः सुतः एतत् आचक्षु भगवन् शिष्यानाक्रमं गुरौ। श्रीभद्रानुवाच इन्द्रस्त्रिभुवनैश्वर्यो मदोल्लङ्घितसत्पतो मरुद्भिर्वसुभिरुद्रैरादित्यैरिभुभिर्निप। श्रीभद्रानुवाच इन्द्रो त्रिभुवनैश्वर्य मदोल्लङ्घितसत्पतः मरुद्भिर्वसुभिरुद्रैरादित्यैरिभुभिर्निप। विश्वेदेवैश्च साध्वैश्च न सत्याभ्यां परिसृतः सिद्धो चरणो गन्धर्वैर्मुनिभिर्ब्रह्मवादिभिः।
विद्याधराप्सरो किन्नरैपतगोरगै निशब्यमानो मगवान् स्तूयमानश्चो भारत उपगीयमानो ललितमस्तानाध्यासनाश्रितः पाण्डोरेनातोपत्रेण चन्द्रमण्डलचारुणा युक्ताश्चान्नै पारोमेष्ट्वैश्चामरो व्यजनादिभिः विराजमानः पौलम्या विराजमानः पौलम्या स्वहार्दासनायाभृशं स्वहार्दासनयाभृशं स यदा परमाचार्यं देवानम् आत्मनश्च स यदा परमाश्चर्यं देवानाम् आत्मनश्च नाभ्यानन्दतो साङ्प्राप्तं प्रत्युत्थानसनादिभिः वाचस्पतिं मुनिवरं वाचस्पतिं मुनिवरं सूरासूरो नमस्कृतं नोच्चाचलासनाद् इन्द्रः पश्यन् ओपि सभागतम् ततो निर्गतो सहसा कविरङ्गिरसः प्रभुः आजजौ सगृहं तुषीं विद्यानो श्रीमद्विक्रियां तर्हि एव प्रतिबुद्धेन्द्रो गुरुहेलनमात्मनः गर्हयामासो सदसि स्वयम् आत्मनम् आत्मना अहो बतो मया असाधुकृतं वै जदब्रबुद्धिना जन्मैश्वर्यो मर्त्येन गुरुः सदसि क्राक्कितः को गृध्येत पण्डितो लक्ष्मीं त्रिभिष्टपतेरपि जयामहासुरं भावं नितो अद्दो विबुधेश्वरः जयाहम् असुरं भावं नितो अद्दो विबुधेश्वरः जो पारमेष्टं धीशनम् अधितिष्ठन् न कञ्चनो प्रत्युत्तिष्ठेद् इति ब्रुयोर्धर्मं तेन परं विदुः तेषां कूपतो दृष्टीनां पततां तमसि हि अधो तेषां कुपातो दृष्टेनां पततां तमसि अधः जे सद्दोधूर्वचस्ते वै मज्जन्ति अश्नुप्रभा इव अथा अहम् अमरो चार्योगनाधीषणं द्विजं प्रसादयिष्ये निषटः सृष्णातच्चरणं स्पृशन् एवं चिन्तयतस्तस्यो मघोनो भगवान् गृहात् बृहस्पतिर्गतो अदृश्वां गतिमाध्यात्ममायया गुरोरनादिगतः संज्ञां परीक्षन् भगवान् सराट् धायन् धियासुरैर्युक्तः शर्मो न अलभतात्मनः तच्छ्रुत्वैव असुरः सर्वे आश्रितोऽनुसनं मतं तच्छ्रुत्वैव असुरः सर्वे आश्रितौ शनसं
आश्रित ओषो न सम्मतम देवानु प्रत्युद्वमं चक्रुर दुर्मदा आतुतायिनः त्वैर्विसृष्टेषु भीस्तिक्ष्णैर् निर्भिन्याङ्गो उरुबाहवः ब्राह्मणं शरणं जगमुः सहेन्द्रा नतकन्दरा त्वां तथाभोदितानो भिक्षो भगवान् आत्मभूरजः कृपया परय्या देव उवाचो परिशान्तयन् शिवमुवाचो अहो वतो सुरश्रेष्ठा हि अभद्रं वकृतं महत् अहो वतो सुरश्रेष्ठा हि अभद्रं वकृतं महत् ब्रह्मिष्टं ब्राह्मणं दान्तं ऐश्वर्यात्ना अभनन्दत तस्यामयनश्वासित् परिभ्योपराभव तस्यायम् अनयश्वासित् परिभ्यो वः पराभवः प्रक्षीणेभ्यो स्ववैरिभ्यो समृद्ध्वानञ्चो यत्सुरः मघवनो दिशतो पश्यो प्रक्षीणानो गुर्वातिक्रमत् मघवनो दिशतो पश्यो प्रक्षीणानो गुरुवतिक्रमात् सम्प्रति उपचितान् भूयोः काव्यम् आराध्य भक्तितः आदोदीरणो निलयनं मामोऽपि भृगुदेवतः त्रिपिष्टपं किं गणयन्ति अभिद्वमन्त्रा भृगूनामनुशिक्षितार्थ त्रिपिष्टपं किं गणयन्ति अभिद्वमन्त्रा भृगूणानुशिक्षितार्थः न विप्रगोविन्दो गोविस्वरानं भवन्ति अभद्राणि नरेश्वरानं यद्विश्वरूपं भजतासु विप्रं तपस्वीनं त्राष्टं अथात्मोवन्तं सभाजीत्व अर्थानुस विधास्वते वो यदि खमीष्वध्वम् उताश्वकर्म त्वद्विश्वरूपं भजतासु विप्रं तपस्वीनं त्राष्टोमथात्मवन्तं सभाजीत अर्थानुस विधास्वते वो यदि क्षत्रियस्वध्वम् उताश्वकर्म यदि खमिष्वाध्वमुतास्वकर्म त्वद्विश्वरूपं भजतासु विप्रं तपस्वीनं त्राष्टं मथात्मवन्तं सभाजीत अर्थानुस विधास्वते वो यदि खमिष्वाध्वमुतास्वकर्म यदि खमिष्वाध्वमुतामस्वकर्म शिशुकुवाचो त एवम् उदितराजन् ब्रह्मणा विगतो यरः ऋषिं त्राष्टम् उपव्रजो परिसज्जेदम् अबुव्रणोऽसि देवावचुः वयं ते ओथितयो प्राप्ता आश्रमं भद्रमस्तु ते कामो सम्पाद्यतां तातो पितॄणां समयोचिता पुत्राणां हि परो धर्मः पितृशुश्रूणं शुश्रूषणं सताम् उपि पुत्रोऽवतां ब्रह्मन् किमुतो ब्रह्मचारिणम् आचार्यो ब्रह्मणो मूर्तिः पिता मूर्ति प्रजापतिः भ्राता मरुत्पतिर्मूर्तिर्माता साक्षात् खितेस्तनुः दयाया भगिनी मूर्तिर्धर्मस्वात्मो अतिथिः स्वयं
अग्नेरभ्यागतो मूर्तिः सर्वभूतानि चात्मनः तस्मात् पितॄणाम् आर्तानां तस्मात् पितॄणाम् आर्तानां आर्तिं परोपराभवं तपसापोनयस्तातो संदेशं कर्तुम् अर्हसि वृणीमहे तोपाध्यायं ब्रह्मिष्टं ब्राह्मणं गुरुं यथाञ्जसा विजयस्वामः स्वपत्न्यांस्तवो तेजसा न गर्हयन्ति हि अर्थेषु न गर्हयन्ति अर्थेषु जविष्टाङ्घ्रिभिवादनं न गर्हयन्ति हि अर्थेषु जविष्टाङ्घ्रिभिवादनं न गर्हयन्ति हि अर्थेषु जविष्टाङ्घ्रिभिवादनं छन्दोभ्यो अन्यत्रो न ब्रह्मन् वयोज्येष्ठस्य कारणं श्रीऋषिवाचो अभ्यर्थितः सुरगणैः पौरोहित्ये महातपः स विश्वरूपस्तान् आहो प्रसन्नस्नख्नया गिरा श्रीविश्वरूपाचो विगर्हितं धर्मशीलैर्ब्रह्मवर्चो उपव्ययम् कथं नु मद्विधो नाथ लोकेशैरसि रवियाचितः श्रीविश्वरूपाच विगर्हितं धर्मशीलैर्ब्रह्मवर्चो उपव्ययम् कथं नु मद्विधो नाथ लोकेशैरभिजाचितम् प्रत्याख्यास्यति तच्छिष्यो स एव स्वार्थमुच्यते अकिञ्चनानां हि धनं शीलोञ्छनं तेनेहो निवृत्ति साधु सत्क्रियः अकिञ्चनानां हि धनं क्षीलोञ्छनं तेनेहो निर्वर्ति साधु सत्क्रिया अकिञ्चनानां हि धनं क्षीलोञ्छनं तेनेहो निर्वर्ति तु साधु सत्क्रियः कथं विगर्ह्यं नु करोमि अधीश्वरः पौरोद्धसं हृष्यति जेनो दुर्मतिः तथापि न प्रतिब्रूयां गुरुभिः स्वार्थितं कियत् भवता अपार्थितं सर्वं प्रार्थनोय रथैश्च साधये तथापि त प्रतिब्रूयां गुरुभिः प्रार्थितं कियत् भवतां प्रार्थितं सर्वं प्राणैरथैश्च साधये भद्रानिर्वाच तेभ्यो एवं प्रतिश्रुत्यो विश्वरूपमहातपः पौरोहित्वं वृतश्चक्रे परमेन समाधिना शुरोद्दिशां श्रियं गुप्तां मौशोनस्वापि विद्यया शुरोद्दिशां श्रियं गुप्तामौशोनस्वापि विद्यया शुरोद्दिशां श्रियं गुप्तां औशोनस्वापि विद्यया आच्छिद्दामदात् महेन्द्रायो वैष्णवा विद्वया विभु सुरोद्दिशं श्रियं गुप्त्याम् औशोनस्वापि विद्वया
अच्छिद्वा ददात महेंद्रायो विश्वभाविद्या विभु जया गुप्तो सहस्राक्षो जिगो सूरचमूर विभु जया गुप्तो सहस्राक्षो जिगो असुचरम उर्विभु जया गुप्तो सहस्राक्षो जिगो असुरो चमूर विभु त्वां प्राहो स महेन्द्रायो विश्वरूप उदारधि जया गुप्तो सहस्राक्षो जिज्ञे असुर चमूर्विभुः जया गुप्तो सहस्राक्षो जिज्ञे असुर चमूर्विभुः जया गुप्तो सहस्राक्षो जिज्ञे असुर चमूर्विभुः त्वां प्राहो स महेन्द्राय विश्वरूप उदारधि इति श्रीमद्भागवत महापुराण परमहंस संहितायां वयस्कचान इति श्रीमद्भागवत महापुराण संहितायां वैयासिकां वैयासिकां षष्ठस्कन्धे विश्वरूपोपाख्यानं सप्तमोऽध्यायः समाप्तः अथो श्रीमद्भागवत महापुराण परमहंस संहितायां वैयासिकां षष्ठस्कन्धे अष्टमोऽध्यायः परमहंसि राजुवाच जया गुप्तः सहस्राक्षो सावाहानो रिपुसैनिकानो किरण्येव विनिर्जितो त्रैलोक्या भुजे श्रियं भगवान् स्तन्मक्षाहि वरमो नारायणात्मकं यथातथायिनो शत्रून् जिनो गुप्त अजयन्मृधि श्रीभद्राय निर्वाच ब्रीतः पुरोहितत्राष्टो महेन्द्रान् महेन्द्रायानुपृच्छति नारायणाक्षं वरमाहु तदी हैको मनाश्रृणोसि विश्रुवाच धौताघ्री पानी रचमो सपवित्र उदनमुख कृतो संयो करण्यास मंत्रभ्यां बाहुयतो शुचिः नारायण परम ब्रह्म संयज्येद भयमागते पादयोर्जानुनोर उरुदरे हृदि अथोरोसि हृदोत्थरोऽसि मुखे शिरस्यानुपूर्वात् ओङ्कारादीनि विन्यसेत् ॐ नमो नारायणेति विपर्ययामथापि वा करन्यासं ततो कुर्याद्दादोऽक्षरविद्वया प्रणवादीर्यकारन्तु मङ्गुल्लि अङ्गुष्टो पर्वसु नश्यत् हृदयो ओङ्कारं विकारमो नमूर्धनि यकारस्तु भ्रूवोर्मध्ये नकारं शिखया नश्येत् विकारं नित्ययोर्जञ्जन्नकारं सर्वसन्धिषु मकारं मन्त्रमुद्दिश्यो मन्तो मुक्तिर्भवेद्बुधः सविसर्गं फडन्त्वं तत्सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नम इति आत्मानं परमं धायेत् ध्येयं षट्शक्तिभिर्युतं विद्याते यस्तपोमूर्तिमिमं मन्त्रमुदाहरेत् ओम हरीर विदध्यात् ममो सर्वो रक्षां नस्तांघ्री पद्महो पतगेन्द्रपिष्ठे दरारी चरमासि गदेषु चापो पाशानो दधा आत्मनं धर्मं धारयेत् ध्येयं षटो शक्तिभिर्युतं विद्याते यस्तपो मूर्तिमिमं मन्त्रमुदाहरेत् ओम हरिर्विदध्यात् मम सर्वरक्षां नस्तांघ्रि पद्मः पतगेन्द्रपृष्ठे दरारी चरमासि गदेषु चापोपासान् दधान अष्टगुण अष्टबाहु जलेषु मां रक्षतु मत्सो मूर्तिर्जदज्ञनेभ्यो वरुणस्य पाशात् स्थलेषु मया बोटु वामोनो अव्यात् त्रिविक्रमः खे अवतु विश्वरूपः दुर्गेषु अटव्याजी मुखादिषु प्रभुः पायात् नृसिंहसूरयूथपोपारिः विमुञ्चतो यस्सो महाट्वहासं दिशो बीनेर्दुन्यो पतंश्च गर्वः
रक्षत्वसो मध्वनि यज्ञकल्पः सदंश्रयोन्नीतो धरो वराहो रामो अद्रिकुटेषु अथो विप्रोवासे सलक्षणाभ्यात् भरताग्रजोऽस्मानो माम उग्रो धर्माद् अखिलात् प्रमादात् नारायणः पातु नरश्चाशात् दत्तस्तु अयोगात् अथो योगनाथः पयात् गुणेश कपिलः कर्मबन्धात् सनत्कुमार अबोतु कामो देवाधयो शीर्षामाङ् पतिदेव हेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कुर्मो हरिर्मां निरयाद् अशेषात् धन्वन्तरीर्भगवानो पातु अपत्यात् दन्द्यात् भयाद्वृषभो निर्जितात्मा यज्ञस्यु यज्ञश्च लोकदेवतात् जनान्तरात् बलोगनात् क्रोधो वशात् इन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पषण्डगण प्रमादात् कल्किः कलेः कालो मलत् प्रपातु धर्मो भया धर्मो बनायरु कृतावतारः मां केशवो गदाया प्रातुरभ्याद् गोविन्दो आसंज्ञो भमक्तवेणुः नारायणः प्राण्यः उदात्तशक्तिर्मद्वन्दीने विष्णु रिन्दपाणिः देवो अपोराह्णे मधुहोग्रधन्या स्वायं त्रिधामावतु माधवो मां दोषे ऋषिकेशो उतार्धो रात्रे निशीतो एक अवतु पद्मनाभः श्रीवत्सो धामापोरत् शिवत्सो धामापरत्रो शिवत्सो धामापररात्रो शिवत्सो धामापररात्रो ईशः प्रत्यूष ईशो अशीधरो जनार्दनः दामोदरो अभ्यात् अनुसन्ध्यं प्रभाते विश्वेश्वर भगवान् कालमूर्तिः चक्रम जुगान्तो नलो तिग्ननेमि चक्रम जुगान्तो नलो तिग्ननेमि भ्रमत् समन्तात् भगवत् प्रयुक्तं दन्दग्नि दन्दग्नि अरिशैन्यमाशु कक्षं यथा वातु शकोहुताशः गदे अशनिस्पर्शनो विस्फुलिङ्गे निष्पिण्डि निष्पिण्डि अजितो प्रियासि कुष्माण्डो वैनायको यक्षो रक्षो भूतो गृहांश्च चूर्णय चूर्णय हरिणो कुष्माण्डो वैनायको यक्षो रक्षो भूतो गृहांश्चूर्णयो चूर्णयारिण त्वं यातु धानो प्रमोतो प्रेतो मातृपिशाचो विप्रग्रहो घोरो दृष्टिन दरेन्द्रो विद्रावयो कृष्णो पुरीतो भीमोऽश्वनो हरिर्हृदयानिकम्पयन् त्वं तिग्मो धारासि बरारिसैन्यमीशो प्रयुक्तो मम छिन्दि छिन्दि चक्षुंसि चक्षुंसि चर्मणो शतुश्चन्द्रोच्छादयो दिशामघूनां हरूपापचक्षुषां जन्मोभयो गृहेभ्यो जन्नो भयं गृहेभ्यो अभूत् केतुभ्यो निर्भो एव च सरीसृपेभ्यो दंष्टिभ्यो भूतेभ्यो अंहोभ्यो एव च अहंहोभ्य एव च सर्वन्नितानि सर्वन्नितानि भगवन्नामो रूपाणि कीर्तनात् प्रयन्तु संशयं सद्यो येन श्रेयः प्रतीपकः गरुरो भगवान् स्तोत्र स्तोवोश्चन्दोमयः प्रभु रक्षोतु अशेष कृच्छेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्भो हरिर्नामो रूपो जानायुधानिन सर्वापद्भ्यो हरिर्नाम रूपो जानायुधानिन बुद्धेन्द्रियमनो प्राणान् पान्तु पर्षदभूषणः यथा हि भगवानेव वस्तुतः सदसच्च यत् सत्येन अनेन न सर्वे यान्तु नासमुपद्रवः
चतैकात्मानुभावानं विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः समायया तेनैव सत्यमानेन सर्वज्ञ भगवान् हरिः पातु सर्वैः स्वरूपैर्न यथा सर्वत्र सर्वगः विदिक्षु दिक्षुर्धक्ष विदिक्षु दिक्षोर्धमदः समन्तात् अन्तर्बहिर्भगवान् नारसिंहः विदिक्षु दिक्षोर्धमदः समन्तात् अन्तर्बहिर्भगवान् नारसिंहः प्रहापयत् लोको भयं स्वानेन स्वतेजसाग्रस्तसमस्ततेयः भगवान् इदम् अख्यातं वर्म नारायणात्मकं विजेष्यसेऽञ्जसा येन दंशितो असुरजूतपान एतद्धारयमानस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृश्येत् शब्दः साद्दशात् स विमुच्यते न कुतश्चित् भयं तस्यो विद्वां धारयतो भवेत् राजोदस्यो गृहादिभ्यो आध्यादिभ्यश्च कर्हिचित् न कुतश्चित् भयं तस्यो विद्वां धारयतो भवेत् राजोदस्यो गृहादिभ्यो वैद्याधिभ्यश्च कर्हिचित् इमां विद्वां पुरा कश्चित् कौशिको धारयन् द्विजः जोगोधारो नया साङ्गं जहौ स मरुद्वन्नि तस्योपरि विमानेन गन्धर्वपोतिरेकुदा जजौ चित्तरतः स्त्रीभिर्वृतो यत्रो द्विजक्षयः गगनात् न पतत् सद्दः स्वाभिमानो झवाक्षिरः स बालिखिल्लवचनात् अस्तिन्नि आदायो विस्मितः प्राच्य प्राची सरस्वत्यां स्नात्या धाम समन्यगात् शिशुगुवाच ज इदं शृणुवत्काले यो धारयति चादृतः त्वं नमस्वन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्याम् अधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यो लक्ष्मीं भुभुजे विनिर्जितो मृधे असुरान् इति श्रीमद्भगवद्गीतामहापुराणे परमहंससंहितायां वैयासिक्षां षष्ठस्कन्धे नारायणो वर्मोपदेशो नाम अष्टमोऽध्यायः समाप्तः अथो श्रीमद्भगवद्गीतामहापुराणे परमहंससंहितायां वैयासिक्षां षष्ठस्कन्धे नवमोऽध्यायः प्रारम्भः श्रीसुकुवाच तस्यासन विश्वरूपस्य शिरांसि त्रीणि भरत शिशुवाच तस्यासन विश्वरूपस्य शिरांसि त्रीणि भारत सोमोपीथम् सुरापीथम् अन्यादम् इति सुश्रुमो स वै बर्हिषि देवेभ्यो भागं प्रत्यक्षम् उच्चकै अददत् अद्दस्य पितरो देवः स्वपश्रयं निपो स एव हि ददौ भागं परक्षं मसुरान् प्रति यजमानो अभयद्भागं यजमानो अवहद्भागं यजमान अवहद्भागं मातृस्नेहो वशानुगः स एव हि ददौ भागं परक्षोम् असुरान् प्रति यजमानो अवहद्भागं यजमान अवहद्भागं मातृस्नेहो वशानुगः तद्देव हेलनं तस्यो धर्मालीकं सुरेश्वरः आरक्षोत्तरशाभीतः तत्सिष्णानि अच्छिनदृशा सोमोपितस्तु यत्तस्यो शिर आसीत् कपिञ्जलः कलौविङ्को सुरापीथम् अन्यादं यत् स तितिरिः ब्रह्मोहत्याम् अञ्जलिन जग्राहो यद्यपि मेश्वरः संवत्स्वरान्ते तदघं भूतानां स विशुद्धये भूमि अम्बु द्रुमो योषिद्भ्यो चतुर्ध्या व्यभोजत् हरिः भूमिस्तुरीयं जग्राहो खातु पुरवारेण वै
इडीनम ब्रह्महत्तायम रूपम भूमौ प्रदिश्वते तुरियम छेदो विरोहेण वरेण जगृहुर्द्रुमः तेषां निर्यासो रूपेण ब्रह्महत्त्वा प्रदिश्वते शश्यत्कामो वरेणांश स्तुरियम जगृहु स्त्रियः रजो रूपेण त्वा रजो रूपेण त्वासु अंहो मासि मासि प्रदिश्वते द्रव्यो भूयो वरोने पास्तुरियं जगृहुर्मलं तासु बुद्बुद फेनाभ्यां दृष्टं तद हरति क्षिपन् हतो पुत्रः ततः स्रष्टा जुहावेन्द्रायो शत्रवे इन्द्रो शत्रो विवर्धस्य मा चिरं जोहि विद्विषम् अथाहन्यहार्जो पचनात् दुःखित घोरदर्शनः कृतांत इव लोकानां जुगांत समये यथा विश्व विवर्धमानं तमीषुमात्रं दिने दिने विश्व विवर्धमानं तमीषुमात्रं दिने दिने दग्धशैलो प्रतिकासं संध्याभ्रो निको वर्चसम तप्तोताम्रो शिखा सृष्णु मध्यान्यार्कोग्रलोचनम् देदीप्यमाने त्रिशिखे शूलो आरोप्य रोदसी नित्यन्त्यम् उन्नदनन्त च चालयन्तं पदामहि देदीप्यमाने त्रिशिखे शूल आरोप्य रोदसी देदीप्यमाने त्रिशिखे शूल आरोप्य रोदसी नित्यन्त्यम् उन्नदन्तं च चालयन्तं पदामहिं दरी गंभीरो भक्तेन पिबता च नवस्वलं लिहता जिह्वयार्खानि ग्रसता भुवनत्रयं दरी गंभीर वक्त्रेण पिबता च नवस्वलं लिहता जिह्वयार्खानि ग्रसता भुवनत्रयं महता रौद्रोदंष्ट्रेण जिम्बमानं मुहुर्मुहुर्भीतस्रा दुद्रुवुर्लोका भिक्षु सर्वे दिशादशो महता रौद्रोदंष्ट्रेण जिम्बमानं मुहुर्मुहुर्वित्रस्ता दुद्रुवुर्लोका भिक्षो सर्वे दिशो दशो जेनावृता इमे लोकः तपसा त्राष्ट्रमूर्तिना सवैवृतो इति प्रोक्तः पापो परमो दारुणः त्वं निर्जगमुर्भिद्रुतो सगना विभुदर्शवः स्वैर्दिव्यास्त्रो अस्त्रौघै सो अग्रसत्तानि कृष्णसः त्वं निर्जगमुर्भिद्रुतो सगना विभुदर्शवः स्वैर्दिव्यास्त्रौ शस्त्रौघैर् सोऽग्रसत् तानि कृष्णसः ततस्ते विस्मिता सर्वे विषण्या ग्रस्तो तेजसा
त्वं निर्जगमुर रोहितुत्र सगणा विभुदर्शभा स्वै स्वैर दिव्यास्त्रो शस्त्रो वै सोग्रशत्वानि कृष्णसह ततस्ते विस्मितः सर्वे विषण्या ग्रस्ततेयसः प्रत्यञ्चम आदि पुरुषम उपतस्तु समाहितः श्रीदेवा उचु बाह्यांबराग्नि अपो श्रीदेवाचु वायु श्रीदेवाचु वायु अंबराग्नि अपो श्रीदेवाचु बाह्यांबराग्नि अपो खीतयो स्त्रिलोक्या ब्रह्मादयो जे वयम् उद्दिजन्तः वायु अंबरो अग्निरापो खीतयो स्त्रीलोका ब्रह्मादयो जे वयम् उद्दिजन्तः हरामजस्मै बलिमान्तको असौ बिभेति जस्माद् अदरे जस्मादरणं ततो अस्तु न सिदेवाचु वायु अम्बोरग्नि अपो खीतयो स्त्रीलोका ब्रह्मादयो जे वयम् उद्दिजन्तः हरामजस्मै बलिमन्तको असौ बिभेति जस्मादरणं ततो अस्तु न सिदेवाचु वायु अम्बोरग्नि आपो खीतयो स्त्रीलोका ब्रह्मादयो जे वयम् उद्दिजन्तः हरामजस्मै बलिमन्तको असौ बिभेति जस्मादरणं ततो अस्तु न अविस्मृतं तं परिपूर्णकामं सेनैव लाभेन समं समं प्रशान्तं विनो उपसर्पति अपरं हि वालिशः स्वालाङ्गूलेन अतीतितर्ति सिन्धुं यस्सूरुशृङ्गे जगतिं स्वनाभं मनोर्यथावध्यो ततार दुर्गं स एव नस्तु नस्त्राष्टु भयात् दुरन्तात् स एव नत्राष्टु भयात् दुरन्तात् त्राताश्रितानो तताश्रितानो बरो बारीचरो योऽपि नूनं जसो उरुसिंहे जगतिं स्वनाभं मनोर्यथावध्यो ततारु दुर्गं स एव नस्त्राष्टो भयात् दुरन्त्यात् त्राताश्रितानो बारीचरो योऽपि नूनं पुरा स्वयंभूरोऽपि संयमाम्भोऽसि उदीर्णवातोर्मीरवैकराले एको अरविन्दात् पतितहस्ततारो तस्माद् भयाद् येन सह नो अस्तु पारः ज एक ईशो निज मायया न ससर्ज जेनानु सृजाम विश्वं वयं न यस्यापि पुरः समीहतः पश्यामलिङ्गं पृथगीशमानिनः जो न सपत्नैर्भृशमर्दमानानो देवर्षितिर्यङ्निषुनित्व एव कृतावतारहस्तनुभिः समायया कृत्वात्मोषात् पाति युगे युगे च तमेव देवं वयमात्मदैवतं परं प्रधानं पुरुषं विश्वमन्यं व्रजाम सर्वे शरणं शरण्यं शानां स नो धाश्वती स्वं महात्मा श्री सुकुवाच इति तेषां महाराजो सुराणामुपतिष्ठतां प्रतीक्षां दृश्यभूत्
दाभि शंख चक्र गदाधर शिशुकवाचो इति तेषां महाराजो शुरानां उपतिष्ठतम प्रतिच्छां दिशो भूदाभि प्रतिच्छां दिशो भूदाभि शंख चक्र गदाधर आत्मतुल्य षडोशोभिर् पिना श्री कौस्तुभो कौस्तुभो बिना शिवस्व कौस्तुभो शिशुकवाच इति तेषां महाराज सुरानाम उपतिष्ठतां प्रतिच्छां दिशो भूदाभिः शंखचक्र गदाधर आत्मतुल्यैः षडोशोभिर् बिना शिवस्व कौस्तुभो कौस्तुभो पर्युपासितम् उन्नेद्रो शरदो अम्बुरुहे क्षणम् दृष्ट्वा तम् अवनौ सर्वे क्षणहल्लादो विक्लवः दृष्ट्वा तम् अवनौ सर्वे क्षणहल्लादो विक्लवः दृष्ट्वा तम् अवनौ सर्वे क्षणहल्लादो विक्लवः दण्डवत् पतिता राजन् शनैरुत्थायो तुष्टुभु से देवाउचु नमस्ते यज्ञवीर्यायो वयसे ऊत ने ते नम से देवाउचु नमस्ते यज्ञवीर्यायो नमस्ते यज्ञवीर्यायो वयसे ऊत ते नम नमस्ते हि अस्तचक्राय नम सुपुरुहूतये से देवाउचु नमस्ते यज्ञवीर्यायो वयसे ऊतो ते नमः नमस्ते हि नमः अस्तश्चक्रायो नमः सुपुरुहूतये श्रीदेवा उचुः नमस्ते यज्ञवीर्यायो वयसे ऊतो ते नमः नमस्ते हि अस्तश्चक्रायो नमः सुपुरुहूतये सिदेवाउचु नमस्ते यज्ञवीर्यायो वयसे ऊत ते नमः नमस्ते हि अस्तोश्चक्रायो नमः सुपुरुहूतये सिदेवाउचु नमस्ते यज्ञवीर्यायो वयसे ऊत ते नमः नमस्ते हि अस्तोश्चक्रायो नमः सुपुरुहूतये जत्ते गतीनां तिस्त्रीणाम् इशितुः परमं पदं नर्वाचीन विसर्गस्सु धातुर्विदितुम् अर्हसि जत्ते गतीनां तिस्त्रीणाम् इशितुः परमं पदं नर्वाचीन विसर्गस्सु धातुर्विदितुम् अर्हति ओं नमस्तेऽस्तु भगवान् नारायणो वासुदेवादिपुरुषो महापुरुषो महानुभावो परमो मंगलो परमकल्याणो परमकारुणिका केवलो जगदाधारो लोकैकनाथो सर्वेश्वरो लक्ष्मीनाथो परमो हंसो परिव्राजकोई परमेन आत्मो जोगो समाधिना परिभावितो परिस्फुटो पारम अहंसो धर्मेण उद्घाटितो तमः कवाटोद्वारे चित्ते अपावृतो आत्मलोके स्वयं उपलब्धो निज सुखानुभवो भवान् दुरवबोधो इवो तवायं विहार जोगो जद असरणो सरीण दुरवबोधो इवो तवायं विहार जोगो याद असरणो असरीरो इदं मनोवेक्षितास्मत् समवायो आत्मो नैवाक्रियमानेन सगुणम अगुणः सृजोसि पासि हरसि अथो तत्रो भगवान किं देवदत्तो बद इह गुण विसर्ग पतितो पारतंत्रेण सक्रीतो कुशो
कुशला कुशलो फलम उपाददाति अहोषी अहोषीदात्मराम अहोषीद अहोषीदात्मराम उपशमशील समं समंजसो दर्शनो उदास्तो इति हो बाबो न विदामः न हि विरोधो उभयो भगवती अपरिमित गुणगणो ईश्वरी अनुवा अनुभो अनुभगाज्यो महात्म्ये अर्वाचीन विकल्पो वितर्को विचारो प्रमाणाभासो कुतर्क शास्त्रो करिलांतः करणासायो दुरवग्रहवादिनं विवादानवसरो उपहरत समस्तो मायामये किवालो एवात्मो मायाम अंतर्धायो कोनु अर्थ दुर्घटो इवो भवति सर्वोदयाभावात् अथो अत्रो भवान् किं देवो दत्तो वद इहो गुणो विसर्गपतितो पारतंत्रेण सकृतो कुशला कुशलो फलम उपाददाति अहोषीद आत्मा रामो उपशमशीलः समंजसो दर्शनो उदास्तो इति हो बाबो न विदामः न हि विरोधो उभयम् भगवती अपरिमित गुणगणो ईश्वरी अनवगाह्य महात्म्ये अर्वाचीन विकल्प वितर्को मयामयी केवलो एवात्ममायान्तर्धायो कोनु अर्थ दुर्घटो इवो भवति सर्वोदयाभावत् समो विषमं मतीनां मतो मनुसरसि यथा अर्जुनखण्डो सर्पादि धियां समो विषमं मतीनां मतम अनुसरसि यथा रज्जुखण्डः सर्पादि धियां स एव हि पुनः सर्ववस्तुनि स एव हि पुनः सर्ववस्तुनि वस्तु स्वरूपः सर्वेश्वरः सकल जगत कारणो कारणो भूतः सर्वो प्रत्योगात्मत्वात् सर्वो प्रत्योगात्मत्वात् सर्वो गुणाभासो उपलक्षित एवो एको एव परजो वशेत स एव हि पुनः सर्ववस्तुनि वस्तु सर्वो सर्वेश्वरः सकलो जगतो कारणो कारणभूतः सर्वो प्रत्योगात्मत्वात् सर्वो गुणाभासो उपलक्षितो एको एव परजो वशेषितः अताहो बाबो तबो महिमामृतो रसो समुद्रो विप्रुषा शकित लीलया स मनीषी निस्संदो माना नवरतो सुखेन विस्मारित दृष्टि श्रुति विषयो सुखो लेशाभासः परमो भागवता एकांतीनो परमो भागवता एकांतीनो भगवती सर्वभूतो प्रियो सुहृदि सर्वात्मनि निरतो निवृत मनसः कथम उहो वा एते मधुमथनो पुनः स्वार्थो कुशला हि आत्मो प्रियो सुहृदः स्वादवस्त्वच्चरणाम्बुजासु स्वादवः साधवस्त्वच्चरणाम्बुजानु सेवां विश्रियन्ति न तत्रो पुनरयं संसार पर्यावतु त्रिभुवनात्मो भवनो त्रिविक्रमं त्रिभुवनात्मो भवनो त्रिविक्रमं त्रिनयनो त्रिभुवनात्मो भवनो त्रिविक्रमं त्रिविक्रमो त्रिभुवनात्मो त्रिभुवनात्मो भवनो त्रिभुवनात्म भवनो त्रिविक्रमो त्रिनयनो त्रिलोको मनोहरानुभावो तवैव विभूतयो दीति दनुजादश्चापि दीति दनुजय त्रिभुवनात्मो भवनो त्रिविक्रमो त्रिनयनो त्रिलोको मनोहरानुभावो
तवैवो विभूतयो दीति दनुजा दयोश्चापि तेषाम् उपक्रम समयो अयम् इति स्वात्मो मायया शूरो नरो मृगो मिश्रितो जलो चराकृतिभिर् यथापराधं दण्डं दण्डं दण्डो धरो यदर्थो एवम् एवम् एनम् ओपि भगवन् जहीत्राष्टमूतो यदि मन्नसि अस्माकं तावकानं ततो नतानम् अस्माकं तावकानं ततो नतानं हरे तवो चरणो नलीन जुगल ध्यानानुबद्धो हृदयो निगडानं सलिंगो विवरेणात्मस्वात् कृतानाम् अनुकम्प्यानुरञ्जितो विषादो रुचिरो शिशिरो विस्मितावो लोकेन विगलितो मधुरो मुखो रसामृतकलया च्वान्तहस्तापो मनस्तापो मनो अघार्हसि समयितुं विगोलितमधुरो मुखो रसामृतकलया च्वान्तहस्तापो मनोघार्हसि समयितुं अथो भगवं स्तवा अथो भगवं तवास्माभि अथो भगवं तवास्माभि रखिलो जगत उत्पत्ति स्थिति लयो निमित्तायो मानो दिव्यो माया विनोदस्यो सकलो जीवो निकायानाम् अन्तर्हृदयेषु बहिरपि च ब्रह्म प्रत्याग आत्मस्वरूपेण प्रधान रूपेण च यथा देश कालो देहावस्थान विशेषम जदुपादानो उपलम्बक तयानुभावतः जदुपादानो उपलम्बक तयानुभावतः सर्वो प्रत्ययो साक्षिणी आकाशो शरीरस्य साक्षात् परब्रह्मणः परमात्मनः कियानिहोवार्थो विशेषो विज्ञापनीयः स्वात् विस्फुलिङ्गादिभिरिवो हिरण्यरेतसः अतो एव स्वयं तदुपोकल्पयास्माकं भगवतो परमो गुरोस्तवो चरणो सतो पलाशोच्छायां विविधो ब्रजिनो संसारो परिश्रमो उपोषमो निमुम् उपोसृतानं वयं यत् कामेनोपोषदितः अतो एव स्वयं उपोकल्पायास्माकं भगवतो परमो गुरः स्तवो चरणो सतो पलाशोच्छायां विविधो विजिनो संसारो परिश्रमो उपोषमो नियम उपसृतानं वयं यत् कामेनो उपोषादितः अत एव स्वयं उपकल्पयास्माकं भगवतो परमो गुरुस्तवो चरणो सतो पलाशो छायायां विविधो ब्रजिनो संसारो परिश्रमोपोषमो नियम उपोसृतानं वयं यत्कामेनो उपोषादितः अथो ईशो जहि त्राष्टं ग्रसन्त्यं भुवनत्रयं ग्रस्तानि जेनो नः कृष्णो तेयांसि अस्त्रायुधानि च हंसायो दर्हो निलोयायो हंसायो दर्हो निलयायो निरीक्षकायो कृष्णायो मृष्टोजससि निरुपक्रमायो हंसायो दर्हो निलयायो निरीक्षकायो कृष्णायो मृष्टोजससि निरुपक्रमायो सत्संग्रहायो भवपान्थो निजाश्रमा प्राप्तवन्ते सत्संग्रहायो भवपान्थो निजाश्रमाप्ता
आप्तावन्ते आप्तौ अन्ते परिष्टोगतये हरये नमस्ते हंसायो दर्हो निलयायो निरीक्षकायो कृष्णायो मृष्टजससे निरुपोक्रमायो सत्संग्रहायो भवपान्तो निजाश्रमाप्तौ अन्ते परिष्टोगतये हरये नमस्ते शिशुवाचो अथैव मीडिता शिशुवाचो अथैव मीडिता शिशुवाच अथैव ईडिताता राजन् स्वादरं त्रिदशैर्हरिः समुपस्थानमाकर्णो प्राहो तानो अभिनन्दितः श्रीभगवान्वाचो प्रीतो अहं वः असुरश्रेष्ठा श्रीभगवान्वाचो प्रीतो अहं वः असुरे श्रेष्ठा मधुपस्थान विद्वया आत्मैश्वर्यश्रुतिः पुंसां भक्तिश्चैव जयामयि किं दुरापं मयि प्रीते तथापि विभुदर्शवः मय्येकान्तमतिर्नान्यत् मत्तो वाञ्छति तत्त्वभित् किं दुरापं मयि प्रीते तथापि विभुदर्शवः मयि एकान्तमतिर्नान्यत् मत्तु वाञ्छति तत्त्वभित् न वेदो कृपणः श्रेयो आत्मनो गुणवस्तु दृक् तस्यो तानिच्छतो यच्छेद् यदि न वेदो कृपणः श्रेयो आत्मनो गुणवस्तु दृक् तस्यो तानिच्छतो जच्छेद यदि सोपि तथाविदः न वेद कृपणः श्रेय आत्मनो गुणवस्तु दृक् तस्यो तानिच्छतो जच्छेद यदि सोपि तथाविदः स्वयं निःश्रेयसं विद्वान् न वक्तोज्ञायो कर्महि स्वयं निःश्रेयसं विद्वान् न वक्तोज्ञायो कर्महि न राति रगिण्य अपथ्वं वाञ्छतो ओपि भिषकत्तमः भगवान् जातो भद्रम्बो दद्धञ्चं ऋषिसत्तमं विद्याव्रतो तपः स्वारं गात्रं जाचतो माचिरं भगवान् जातो भद्रम्बो दद्धञ्च ऋषिसत्तमं विद्याव्रतो तपः स्वारं गात्रं जाचतो माचिरं सवा अधिगतो दध्यं अश्रीभ्यां सवा अधिगतो दध्यं अश्रीभ्यां ब्रह्मो निष्कलं जद्वा अश्वशिरोनामो तयो अमरतां व्यधात् दध्यं अथर्वणस्त्रष्टे वर्मोभेदं मदात्मकं विश्वरूपायो यत्प्रदात् त्रष्ट्वा यत् तम् अधास्वतः जुष्माभ्यां जाचितोऽशिभ्यां धर्मज्ञो अङ्गानि दाश्वति जुष्मभ्यं जाचितो अश्विभ्यां धर्मज्ञो अङ्गानि अदास्वति ततः स्त्वैरायुध श्रेष्ठो विश्वकर्म विनिर्मितः जेनो वृत्तो शिरो हत्या मत्तेय उपोभिङ्गितः तस्मिन् विनिहते यूयं तेजो अस्त्रायुध सम्पदः भुयोः प्राप्स्यतो भद्रम्बो न हिंसन्ति च मत्परानो इति श्रीमद्भागवत महापुराणे परमहंसं संहितायां वैयासिक्षां षष्ठस्कन्धे भगवत उपदेश नाम अध्यायः समाप्तः।